श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। द्विदिनव्यापिन्याम् अस्यां राष्ट्रीयसङ्गोष्ठ्यां द्वितीये सत्रे सर्वेभ्योऽपि हार्दं स्वागतं। तत्र अस्य सत्रस्य आध्यक्षं निर्वोढुं प्रार्थिताः सन्ति अस्माकं राष्ट्रीयसंस्कृतसंस्थानस्य संकायाध्यक्षचराः वेदान्ताचार्याः महाबलेश्वर पी भट्टवर्याः। तेभ्यः अहं प्रणतिपुरस्सरं स्वागतं व्याहरामि। एवमेव अस्मिन् सत्रे 6 पत्रप्रस्तोतारः ऑनलाइन माध्यमेन अत्र समाविष्टाः सन्ति। डॉक्टर पुष्कर देव पूजारी वर्याः, एवमेव डॉक्टर आर नवीन वर्याः, श्री आदित्य प्रकाश सुतार वर्याः, डॉक्टर के मनोज्ञा, श्री निरंजन भट्टः, श्री देवज्योति कुंडु इति। एतेभ्यः पत्रप्रस्तोतृभ्यः अपि अहं स्वागतं व्याहरामि। एवमेव अत्र ये विद्वांसः समागताः वर्तन्ते, एवमेव छात्राश्च समवेताः सन्ति भविष्यन्ति च, तेभ्यः सर्वेभ्योऽपि अहं स्वागतं व्याहरामि। तत्रादौ डॉक्टर पुष्कर देव पूजारी वर्यान् अहं सम्प्रार्थये। ते क्यालिकट आदर्श महाविद्यालयस्य केरलस्थस्य सहायकाचार्याः वर्तन्ते। तत्र ते कार्यं कुर्वाणाः सन्ति, प्रथितयशसः सन्ति। वेदान्तिनः डॉक्टर पुष्कर देव पूजारी वर्याः। तानहम् अनुरुन्धे वार्तिकानुसारेण मोक्षस्वरूपमिति विषयमधिकृत्य अस्मान् उद्बोधयन्तु इति। हरिः ओम्। मम ध्वनिः श्रूयते वा? श्रूयते, सम्यक् श्रूयते। श्रीगुरुभ्यो नमः। अधिगच्छति शास्त्रार्थः स्मरति श्रद्धात् यत्कृपालेशत तस्मै नमोऽस्तु गुरवे सदा। तामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सभायै सभापतिभ्यश्च इह उपस्थितान् विदुषः प्रणम्य छात्रांश्च अभिवन्द्य वार्तिककाराणां ग्रन्थान् अधिकृत्य प्रवर्तमानायाम् अस्यां राष्ट्रीयसङ्गोष्ठ्यां वार्तिकानुसारेण मोक्षस्वरूपं यथाकालं यथामति प्रस्तूयते। तत्र तावत् वार्तिककारैरुक्तम् अविद्यास्तमयो मोक्षः सा च बन्धोदाहृतः इति। अन्यच्च तैरुक्तम् निवृत्तिरात्मा मोहस्य ज्ञातत्वेनोपलक्षितः इति। अस्य वार्तिकद्वयस्य निष्कृष्टार्थवर्णनं ब्रह्मानंद स्वामीपादैः अद्वैत सिद्धि व्याख्यायां लघुचंद्रिकायां स्फुटं कृतं वर्तते। तत्रत्यं क्रमम् अनुसृत्यैव मोक्षस्वरूपम् अधुना विचार्यते। तावत् मधुसूदन सरस्वती स्वामीपादैः अद्वैत सिद्धेः मंगले इदमुक्तम् अखण्डधिगोचरो विष्णुः मोक्षं प्राप्त इव स्वयं विजयते इति। अत्र विचारस्य बीजं वर्तते। अखण्डधीः इत्युक्ते संसर्ग अविषयक मनोवृत्ति विशेषः। तादृश मनोवृत्ति विशेष विषयीभूतो विष्णुः मोक्षं प्राप्तः। अत्र अखण्डधीगोचरं विष्णुम् उद्दिश्य मोक्षप्राप्तिर्विधीयते इति प्रतीयते। तत्र उद्देश्यम् अखण्डधिगोचरो विष्णुः, उद्देश्यता अखण्डधिगोचरे विष्णौ, उद्देश्यतावच्छेदकम् अखण्डधिगोचरत्वं, विधेयश्च मोक्षः। अत्र कश्चित् विचारः अस्ति। मोक्षप्राप्तिरूपं विधेयं प्रति अखण्डधिगोचरत्वस्य उद्देश्यता भवति। तथा हि
उद्देश्यतावच्छेदक कालावच्छिन्नत्वं विधेये भासते इति कश्चित् नियमः अस्ति। प्रकृते उद्देश्यतावच्छेदकम् अखण्डधी गोचरत्वं विधेयश्च मोक्षः तथा च यस्मिन् काले अखण्डधी गोचरत्वं तस्मिन्नेव काले तस्य मोक्षः। यत्कालावच्छेदेन विष्णौ अखण्डधी गोचरत्वं वर्तते तत्कालावच्छेदेन तस्य मोक्षः इति अर्थः एतन्नियमानुसारेण प्रतीयते। किन्तु यस्मिन् काले विष्णौ अखण्डगोचरत्वं तस्मिन् काले एव तस्य मोक्षप्राप्तिः कथं वक्तुं शक्यते? अतः इदं वाक्यम् अशुद्धम् अप्रामाणिकम् इति प्रतीयते। एतदुपरि एका शङ्का कर्तुं शक्यते। यदा आत्मनि अखण्डधीगोचरत्वं तदैव तस्य मोक्षप्राप्तिरप्यस्तु का नो हानिः? पूर्वोक्तः नियमः अपि संरक्षितो भवति वाक्यस्य प्रामाण्यमपि रक्षितं भवति इति चेत् तत्र उच्यते यदा अखण्डधीगोचरत्वं तदा तस्य न मोक्षः। कुतः इत्युक्ते तदर्थं मोक्षस्वरूपं चिन्तनीयं वर्तते। अविद्यारूपबन्धशून्य आत्मरूपो मोक्षः। मोक्षस्य अविद्या सामान्याभाववद् आत्मरूपत्वं वर्तते। अविद्या शून्यः आत्मा एव मोक्षः इति कथं लब्धम् इत्युक्ते तदर्थं वार्तिकं परिशीलनीयम् अस्ति। वार्तिकद्वयं परिशील्यते चेत् इदं मोक्षस्वरूपं लभ्यते। विद्यामयो मोक्षः सा च बन्ध उदाहृतः। निवृत्तिरात्मा मोहस्य ज्ञातत्वेन उपलक्षितः इति। मोक्षः कः? अविद्यास्तमयः। अविद्यानिवृत्तिर्मोक्षः। अस्तु, अविद्यानिवृत्तिः किं रूपा इत्युक्ते तदर्थं द्वितीयं वार्तिकम्। अविद्यानिवृत्तिः किं रूपा इत्युक्ते तदर्थं द्वितीयं वार्तिकं वर्तते। तत्र पदयोजना अस्माभिः कर्तव्या। मोहस्य निवृत्तिः ज्ञातत्वेन उपलक्षितः आत्मा इति तत्र अन्वयः। ज्ञातत्व विशिष्ट आत्मा मोक्षो न, किन्तु ज्ञातत्व उपलक्षितम् आत्मस्वरूपं मोक्षः। तर्हि यावत्पर्यन्तम् अखण्डकारावृत्तिस्तिष्ठति तावत्पर्यन्तं ज्ञातत्व विशिष्टः आत्मा एव भवति, न तु ज्ञातत्व उपलक्षितः। अतः वृत्तिकाले न मोक्षः। एवञ्च वार्तिकद्वयपरिशीलनेन अविद्याशून्यः आत्मा मोक्षः इति प्राप्तम्। एतादृशः मोक्षः वृत्तिकाले नास्ति इत्यपि अवगतं। तथा च अखण्डधीगोचरो विष्णुः मोक्षं प्राप्तः इति कथं वक्तुं शक्यते? एतदुपरि एका शङ्का। अखण्डाकारावृत्तिः विद्या यदा वर्तते तदा अविद्या न भवति। प्रकाशकाले ताः न भवति, तत् प्राक्षणपर्यन्तं भवति। तद्वत् अखण्डाकारवृत्तिरूपविद्दशायाम् अविद्यायाः अस्तङ्गतत्वात् अविद्याशून्य आत्मरूपः मोक्षः भवतु इत्युक्ते तत्र उच्यते अखण्डाकारवृत्ति यदा वर्तते तदा अविद्या नास्ति इति न। वार्तिककारैः किमुक्तं? सा च बन्ध उदाहृतः। सा स्थूलरूपा संस्कारादिरूपा च। तथा च अविद्यायाः अस्तमयो नाम अविद्यायाः संस्कारादि कार्यरूपेणापि अनवस्थानम्। तथा च अखण्डाकारदशायाम् अविद्यास्वरूपेण नास्ति चेदपि कार्यरूपे अस्ति इति कृत्वा अविद्या सामान्याभावस्तस्मिन् काले न सिद्ध्यति। एतदुपरि एका शङ्का। जीवन्मुक्तः इति शास्त्रेषु व्यवहारो वर्तते। अस्य व्यवहारस्य कश्चित् भवेदेव। तथा जीवन्मुक्तात्मनि मोक्षो वर्तते, अखण्डधीगोचरत्वं च वर्तते। अतः तयोः एककालावच्छेदेन वृत्तित्वात् विरोधो नास्ति इति चेत् तत्रोच्यते जीवन्मुक्तिः न मुक्तो मोक्षः। जीवन्मुक्तः इति व्यवहारो गौणः। अविद्यायाः अंशद्वयं वर्तते। अविद्यायाः अपगतम् एकम् अंशम् आदाय मुक्तः इति व्यवहारः क्रियते। तत्र जीवन्मुक्तस्य
आवरणांशः अर्थो भवति, विक्षेपांशस्तु अनुवर्तते। अथवा एवं वक्तुं शक्यते, स्थूलाविद्यामात्रास्तमयो जातः स्थूलाविद्यायाः अस्तमयो जातः अविद्यासंस्कारस्तु तस्मिन् काले अनुवर्तते। अतः अविद्यायाः संस्कारादिरूपेणाप्यनवस्थानं तत्र नास्ति। तथा च ज्ञातत्व उपलक्षितः आत्मा इति कः लभ्यते इत्युक्ते विदेहताकालीनः आत्मा एव तादृशो लभ्यते। एवञ्च विदेहताकालीनः अस्तमयः एव मुख्यमोक्षः। एवञ्च किमागतम् इत्युक्ते विद्यावति क्षणे अविद्यास्तमयरूपः मोक्षो नास्ति। तथा च अखण्डधीगोचरो विष्णुः मोक्षं प्राप्तः इति न युज्यते। अखण्डधीगोचरत्वं मोक्षप्राप्तिरूपं विधेयं प्रति उद्देश्यतावच्छेदकं न भवितुम् अर्हति इति पूर्वः पक्षः तत्र वर्तते। वस्तुतः पूर्वपक्ष उपपादनावसरे एव वार्तिकद्वयस्य विमर्शः कृतः, मोक्षस्वरूपं च निरूपितम्। मम विषयः वस्तुतः समाप्तः वर्तते, किन्तु पूर्वपक्षमुक्त्वा समाप्तमाभूत् इति किञ्चित् वाक्यद्वयेन सिद्धान्तमुक्त्वा अहम् उपसंहरामि। तत्र उद्देश्यतावच्छेदककालावच्छिन्नत्वं विधेये भासते इति नियमम् अङ्गीकृत्य खलु अयम् आक्षेपः कृतः। तत्र अयं नियमः न सार्वत्रिकः औत्सर्गिकः इति सिद्धिकारैरुक्तम् अस्ति। तदर्थमेव मिथ्याबन्धविधूननेन इत्यादि पदप्रयोगः क्रियते। तथा च सिद्धान्तपक्षस्य अयमाशयः सः नियमः औत्सर्गिको वर्तते, सति बाधके क्वचित् त्यज्यते। तथा च यदा विष्णोः अखण्डधीगोचरत्वं तत्कालावच्छेदेनैव मोक्षो वर्तते इति सिद्धिकाराणां मतं नास्ति। तथा च एवं रूपेण वार्तिकानुसार अविद्यासामान्याभावदात्मरूपत्वं मोक्षस्य इति उक्त्वा प्रस्तावार्थं मम अवसरं दत्तवद्भ्यः सर्वेभ्यः समायोजकेभ्यः धन्यवादान् वितीर्य विरमामि। श्रीगुरुभ्यो नमः। वार्तिकानुसारेण मोक्षस्वरूपम् इति अमुं विषयमधिकृत्य भाषितवद्भ्यः डॉक्टर पुष्कर देवपूजारी वर्येभ्यः तत्र विभागपक्षतः धन्यवादान् समर्पयामि। तत्र अस्याः संगोष्ठ्याः समन्वयकैः डॉक्टर गणेशेश्वरभट्टैः आदिष्टः अहम् इमां सूचनां तत्र दातुम् इच्छामि सर्वेभ्यः अन्येभ्यः। तत्र 4 वादने इयं संगोष्ठी समापनीया इति कृत्वा तत्र केवलं 12 निमेषाः पत्रप्रस्तुत्यर्थं प्रदीयते इति। तदर्थं समयं मनसि निधाय यथा समयं भवन्तः पत्रं प्रस्तुवन्तु इति सम्प्रार्थये डॉक्टर पुष्कर देवपूजारी वर्येभ्यः कार्तज्ञं निवेदयामि। अग्रे SCS महाविश्वविद्यालयः तमिळुनाडु इति संस्थायां सहाचार्यरूपेण कार्यं कुर्वाणः डॉक्टर R नवीनवर्याः तेपि अत्र इदानीं समागताः सन्ति। तेभ्यः स्वागतम् उक्त्वा सुरेश्वराचार्य विरचित मानसोल्लासे नैयायिकमतप्रतिपादनम् इति विषयम् अधिकृत्य अस्मान् प्रबोधयन्तु इति सम्प्रार्थये। नमस्ते भाई। मंगलम दिशतु मे विनायकः, मंगलम दिशतु मे सरस्वती, मंगलम दिशतु मे महेश्वरी, मंगलम दिशतु मे सदाशिव। आचार्याः महाबलेश्वर भट्टाः सन्ति, तान् नमस्कृत्य समन्वयकाः सन्ति गणेशेश्वर भट्टाः, तानपि अत्र अभिवन्द्य उपस्थितान् सर्वान् च अभिवन्द्य सुरेश्वराचार्य विरचित मानस उल्लास ग्रन्थे यथामति किञ्चित् न्यायमतम् अवलम्ब्य किञ्चित् उपस्थापयामि। तत्र इदं
अयं च ग्रन्थः दक्षिणामूर्ति श्लोकस्य व्याख्यारूपः वर्तते। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यत्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेव अद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये इति। अत्र वस्तुतः सुरेश्वराचार्य कृत वेदांत अथवा प्रतिपादित वेदांत सिद्धांतानां लोकोपकारकत्वं कथम् इति तत्रैव सन्दर्भे मङ्गलश्लोकानन्तरं तैः उक्तं। किमिति उक्तम् इत्युक्तौ आत्मलाभात् परो लाभः नास्तीति मुनयो विदुः तल्लाभार्थं कविस्तौति स्वात्मानं परमेश्वरम् इति तैरेव अत्र स्पष्टं लाभः कः इति। लाभः लोकानाम् उपकारः नाम परमः उपकारः कः इत्येव अत्र चिन्तनीयः, सामान्य उपकारः न। तर्हि कः परो अत्यन्तं महान् लाभः कः इत्युक्तौ आत्मलाभः एव। आत्मलाभः नाम आत्मस्वरूप विज्ञानप्राप्तिरेव अत्र आत्मलाभः इति उच्यते। अतः तदर्थम् अस्माभिः प्रयत्नः करणीयः इत्येव आचार्याणाम् उपदेशः। तत्र तथाविध उपदेशं स्वीकृत्यैव तत्र व्याख्यानमपि कुर्वन्ति। इदानीं न्यायमतप्रतिपादनं किमर्थम् अत्र आगतम् इति काचित् जिज्ञासा विद्यते। अत्र किमस्ति, वेदान्तिनां तत्रापि विशेषतः अद्वैतिनाम् इदं तत्त्वमस्ति, ब्रह्म विवर्त उपादानं भवति, अविद्या परिणाम्युपादानं भवति इति तु तत्त्वमस्ति। तत्र नैयायिकाः वदन्ति जगतः उपादानं परमाणवः, तदेव तैः पूर्वपक्षरूपेण स्वीक्रियते। उपादानं प्रपञ्चस्य संयुक्ता परमाणवः मृदन्वितो घटः तस्मात् भासते न ईश्वरान्वितः। यदि परं ब्रह्म भवद्भिः उपादानं जगतः उपादानम् इति स्वीक्रियते चेत् सर्वत्रापि घटपटादिकम् ईश्वर अन्विततया प्रतीयेत, परन्तु तथा न प्रतीयते। किं कपालान्विततया वा मृदन्विततया वा घटपटादिकं प्रतीयते अस्माकं, न तु ईश्वरान्विततया, नाम ईश्वर उपादेयतया घटपटादिकं न प्रतीयते। यदि ईश्वरः परं ब्रह्म जगतः उपादानमिति उच्येत, वर्त उपादानमिति स्वीक्रियेत, तर्हि ईश्वर अन्विततया एव घटपटादिकं प्रतीयेत, परन्तु तथा न प्रतीयते खलु। अतः परमाणवः एव जगतः उपादानम् इति तत्र पूर्वपक्षः प्रतिपादितः। तदुपरि एतदपि नैयायिकैः उच्यते। इदानीं नीलः घटः वर्तते, तत्र घटे नीलरूपम् अस्ति, तर्हि तत्र समवायिकारणम् उपादानकारणं परमाणुः, तस्मिन् परमाणु नीलरूपम् अस्ति चेदेव कार्ये घटे नीलरूपं स्वसजातीयं नीलरूपं तत्र आरभ्यते इति तु अस्ति तत्त्वम्। अतः परमाणवः एव जगदुपादानम् इति तत्र नैयायिकैः यद् अभिमतं तत् द्वितीयश्लोकेन सुरेश्वराचार्यैः प्रतिपादितमस्ति। परमाणुगता एव गुणाः रूपरसादयः कार्ये समानजातीयम् आरभन्ते गुणान्तरम्। एतत् सन्दर्भे नैयायिकैः परमाणवः उपादानकारणं, तर्हि ईश्वरः कीदृशं कारणम् इत्युक्तौ निमित्तकारणम् इति नैयायिकैः प्रतिपाद्यते। तर्हि कारणम् इत्युक्तौ कारणलक्षणम् अत्र मध्ये प्रस्तूयते। कार्यं कारणलक्षणं नाम समवायिकारणं नाम किम्, असमवायिकारणं नाम किम्, निमित्तकारणं नाम किम् इति अत्र प्रतिपाद्यते। कार्यं यत्र समन्वेति कारणं समवायि तत्
चक्राद्यं साधनं यत्तु घटस्य असमवायि तत्। अत्र एकः विशेषः वर्तते। कार्यं यत्र समवायसम्बन्धेन वर्तते तत् कारणं समवायिकारणम्, अन्यत् सर्वम् असमवायि। चक्राद्यं तावत् असमवायि, घटस्य असमवायि इति श्लोकेन लभ्यते। परन्तु न्यायसिद्धान्ते तावत् चक्रादिकं तावत् निमित्तकारणं कथम् असमवायि इति उच्यते इत्युक्ते तत्र तैः एव तत्र प्रतिपाद्यते असमवायि इत्युक्तौ न समवायि इत्यर्थः। इत्युक्तौ समवायिकारणं परमाणवः, तद्भिन्नम् अन्यत् सर्वमपि असमवायि, चक्रादिकं तावत् समवायिकारणं न भवति इत्येव न्यायसिद्धान्तः अत्र प्रदर्श्यते इति तैरेव तत्र अग्रे व्याख्यानं कृतम्। असमवायि इत्यत्र अ इति भिन्नं पदं निषेधार्थकं, चक्रादिकं न समवायिकारणम् इति भावः। असमवायि इत्युक्तौ असमवायिकारणम् इति नार्थः। यदि तर्हि इदानीं मध्ये अत्र असमवायिकारणद्वयं निरूप्यते। समयाभावात् इदानीम् अग्रे साक्षात् वयम् इदानीं तत्र गच्छामः। अस्य मतस्य न्यायमतस्य खण्डनम् अत्र क्रियते। किमित्युक्तौ तत्र खण्डनार्थमेव द्वितीयश्लोकः अत्र प्रतिपादितः। बीजस्य अन्तरिव अंकुरः जगदिदं प्राङ् निर्विकल्पं पुनः माया कल्पित देश काल कलना वैचित्र्य चित्रीकृतं मायावीव विजृम्भयत्यपि महायोगीव यस्वेच्छया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये इति वेद न्याय मत खण्डनार्थमेव अयं श्लोकः आगतः इति अत्र एवं व्याख्यां नयन्ति सुरेश्वराचार्याः। किमिति श्लोकस्य अर्थं वर्णयामि आदौ। बीजस्य अन्तः अंकुरः यथा वर्तते तथैव इदं जगदपि सृष्टे प्रागपि नामरूपरहितं ब्रह्मणि आसीत्। तत् यदा सृष्टिः भवति तदा नामरूपापन्नं जगत् संजायते। तत्र मायावी अथवा महायोगी यथा स्वेच्छया माया कल्पित देशकाल कलना वैचित्र्य चित्रीकृतं विजृम्भयति तथा श्री दक्षिणामूर्तिः परं ब्रह्म करोति तथाविध गुरवे नमः इति श्लोकार्थः। एतत् अर्थप्रतिपादनेन कथं न्यायमतं खण्डितं भवति चेत् यद् उच्यते अत्र नूतनतया परमाणवः तत्र ते एव कथयिष्यन्ति। अंकुरादि फलान्तेषु कार्येषु अस्तित्वमिष्यते उत आगत्य सम्बद्धाः वटबीजेषु ते कणाः। परमाणवः कथं भोः मध्ये आगताः उपादानत्वेन अभिमताः कथं भवन्ति? अंकुरे अंकुराद्यारभ्य फलपर्यन्तम् अंकुरः सन् फलं सत् इति सत्ताप्रतीतिः अनुगततया दृश्यते। अंकुरः स्फुरति फलं स्फुरति इति स्फुरत्ताप्रतीतिरपि अनुगततया दृश्यते। अस्तित्वं स्फुरत्वं तावत् ब्रह्मणः स्वरूपं तद् अनुगततया वर्तते। अतः ब्रह्मैव उपादानकारणं मध्ये वटबीजेषु ते कणाः परमाणवः कथं वा आगत्य अत्र सम्बद्धाः भवन्ति। अतः परमाणवः न उपादानकारणम् इति सुरेश्वराचार्यैः प्रतिपाद्यते। अपि च कथम् एतत् कारणान्तर्गतं कार्यं बीजस्य अन्तः अंकुर इव इति उच्यते। अत्र अंकुरः कार्यं यदस्ति तद् कार्यं यद् अंकुरादिकम् अंकुरात्मकं कार्यं यदस्ति तद् बीजे अस्ति। तद् सर्वसम्मतं यथा भवद्भिरपि उच्यते। किमिति उच्यते? परमाणु विद्यमानं यदस्ति तदेव सजातीयमेव सजातीय गुणाः एव कार्येषु उत्पद्यन्ते इति भवद्भिरपि उच्यते।
तथा च कारणान्तर्गतं कार्यं सर्वैश्च सम्मतम् इति एतावता किं ब्रह्मणः उपादानकारणत्वं वर्णितम्। इदानीं परमाणूनाम् उपादानकारणत्वं न भवति इति अत्र खण्ड्यते अग्रिमश्लोके। पुष्पे फलत्वम् आपन्ने क्षीरे च दधिताङ्गते विजातीया प्रवर्तन्ते गुणा रूपरसादयः। भवद्भिः किम् उक्तं? परमाणौ ये गुणाः सन्ति सजातीयगुणान्तरं कार्येषु आरभ्यते इति उक्तं। तत् व्यभिचितं। पुष्पे किञ्चित् रूपमस्ति, पुष्पकार्यमस्ति फलं, तत्र भिन्नमेव रूपं दृश्यते। पुष्पगतरूपं यत् अस्ति तत् सजातीयं तु न दृश्यते। अथवा पुष्पे यः रसः वर्तते तत् सजातीयः रसः फले तु न दृश्यते। अतः अत्र व्यभिचारः वर्तते। पुनः क्षीरे च दधिताङ्गते, पुनः क्षीरं दध्नः उपादानकारणमस्ति। क्षीरस्य रूपरसादयः भिन्नाः, दध्नः रूपरसादयः भिन्नाः सन्ति। अतः अत्र परमाणवः जगतः उपादानकारणं न भवन्ति इति स्पष्टं तैः निराकृतमस्ति। एतदुक्त्वा अस्मिन् सन्दर्भे सर्वेभ्यः धन्यवादान् समर्पयामि। मम कृते अवकाशं कल्पितवन्तः श्रीमन्तः गणेशेश्वरभट्टाः तेभ्यः अपि अस्मिन् सन्दर्भे धन्यवादं समर्प्य विरमामि। नमस्कारः। धन्यवादाः डॉक्टर आर नवीनवर्येभ्यः। सुरेश्वराचार्य विरचित मानसोल्लासे नैयायिकमतप्रतिपादनमिति विषयमधिकृत्य अत्यन्तं सुन्दरतया तैः विषयः उपस्थापितः। ते तु अस्मदीयाः एव, अत्रैव ते कार्यं बहुवर्षपर्यन्तं ते अकुर्वन्, अतः तेभ्यः पुनरपि धन्यवादान् अहं व्याहर्तुमिच्छामि। अधुना बेङ्गलूरुतः वेदविज्ञानशोधसंस्थानस्य सहायकाचार्याः, वेदविज्ञानशोधसंस्थाने सहायकाचार्यरूपेण कार्यं कुर्वाणाः श्री आदित्यप्रकाशसुतारवर्याः ते सम्प्रार्थ्यन्ते। भामती प्रस्थानरीत्या सर्वप्रत्ययवेद्ये इत्यादि श्लोकस्य तात्पर्यविचारः इत्यमुं विषयमधिकृत्य उद्बोधयन्तु इति पुनरपि ज्ञापयामि। समयं मनसि निधाय उपस्थापयन्तु। धन्यवादः। श्रूयते वा? श्रूयते। उद्घाट्य योगकलया हृदयाब्जकोशं धन्यैश्चिरादपि यथा रुचिगृह्यमाणः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयस्समे दिशतु शाश्वतिकं मुकुन्दः। नमस्सभायै सभापतिभ्यश्च। साक्षात् विषये प्रवेशं करिष्यामि। बहु पूर्वप्रस्ताविकं सर्वं न कथयामि। तत्र ब्रह्मसिद्धौ चत्वारः काण्डाः वर्तन्ते। ब्रह्मकाण्डः, तर्ककाण्डः, नियोगकाण्डः, सिद्धिकाण्डः इति। तत्र सिद्ध्याख्ये काण्डे एकं वचनं श्रूयते, सर्वप्रत्ययवेद्येऽस्मिन् ब्रह्मरूपे व्यवस्थिते इति। तत्र ब्रह्मणः सर्वप्रत्ययवेद्यत्वम् अनेन वार्तिकेन वचनेन अवगम्यते। तर्हि सर्वप्रत्ययवेद्यत्वं नाम किम् इति चेत् सर्वप्रत्ययविषयत्वं, ज्ञानविषयत्वं। तर्हि ब्रह्मणः सर्वज्ञानविषयत्वम् अनया पंक्त्या लभ्यते। तर्हि सर्वप्रत्ययवेद्यत्वं ब्रह्मणि यदा सिद्ध्यति तदा केचन क्लेशाः सम्भवन्ति। तत्र ब्रह्मणः सर्वप्रत्ययवेद्यत्वं नाम ज्ञानविषयत्वं, ज्ञानविषयत्वं नाम वृत्तिविषयत्वं। यदि ब्रह्मणः वृत्तिविषयत्वम् आयाति तर्हि विमतं मिथ्या दृश्यत्वात् इत्यनुमाने व्यभिचारदोषः सम्भवति। तत्र विमतं मिथ्या दृश्यत्वात् इत्यत्र यः हेतुः दृश्यत्वमिति तस्य तावत् षोढाविकल्पं कृत्वा विचारः कृतः अद्वैतसिद्धौ। तत्र प्रथमः यः विकल्पः वर्तते वृत्तिव्याप्यत्वमिति, तस्य कः अर्थः? वृत्तिविषयत्वं, ज्ञानविषयत्वम् इति। तर्हि इदानीं ब्रह्मणः सर्वप्रत्ययवेद्यत्वकथनेन ब्रह्मणः अपि ज्ञानविषयत्वं सम्पादितं। तथा च ब्रह्मणि तावत् मिथ्यात्वं न वर्तते, परन्तु ज्ञानविषयत्वरूपं दृश्यत्वं वर्तते इति कृत्वा मिथ्यात्वाभाववति ब्रह्मणि दृश्यत्वमस्ति इति कृत्वा व्यभिचारः सम्भवति। तत्र व्यभिचारवारणार्थं बहवः प्रकाराः वर्तन्ते। भामतीकाराः तावत् इत्थं समाधानं तत्र कथयन्ति।
शुद्धस्य ब्रह्मणः तावत् वृत्तिविषयत्वं नास्ति। वृत्तिविषयत्वं ज्ञानविषयत्वं यद्वर्तते तत् शुद्धस्य ब्रह्मणः न सम्भवति, अपि तु यत् तावत् ज्ञानविषयत्वं सर्वत्र उच्यते ब्रह्मणः तत् उपहितस्यैव ब्रह्मणः इति। तर्हि तत्र एकः प्रश्नः सम्भवति, वृत्तिविषयत्वम् उपहितस्य ब्रह्मणः चेत् व्यभिचारः कथं वारितः भवति इति। तर्हि तत्र तु एतावानेव सिद्धान्तः, उपहितस्य ब्रह्मणः उपहितत्वेन रूपेण तावत् मिथ्यात्वं वर्तते एव, अतः मिथ्यात्वाभाववति दृश्यत्वमस्ति इति व्यभिचारः तत्र न सम्भवति इति। परन्तु शुद्धस्य ब्रह्मणः यदि वृत्तिव्याप्यत्वं वृत्तिविषयत्वं नास्ति इति उच्यते तर्हि तत्र केचन क्लेशाः सम्भवन्ति। के क्लेशाः इति चेत्, शुद्धस्य ब्रह्मणः यदि वृत्तिविषयत्वं न उच्यते तर्हि तादृश निश्चयात्मकेन ज्ञानेन यत् फलं सम्पादनीयमस्ति तन्न सिद्ध्यति। किं तत्र फलं सम्पादनीयमस्ति इति चेत्, निश्चयेन संशय विपर्ययादि राहित्यं सम्पादनीयमस्ति। यदि इदानीं शुद्धस्य ब्रह्मणः निश्चयात्मक ज्ञान विषयत्वं न उच्यते तर्हि तद्विषयक संशय विपर्ययादि निवृत्तिः न स्यात्। अपि च ब्रह्म यदि वृत्तिव्याप्यं न स्यात् तर्हि अज्ञाते धर्मिणि कस्यचित् धर्मस्य निषेधो वा विधानं वा कर्तुं न शक्यते इति कृत्वा, यथा अज्ञाते घटे कस्यचित् धर्मस्य विधानं वा निषेधो वा न युज्यते, तद्वत् ब्रह्म यदि अज्ञातं ज्ञान विषयः न भवति तर्हि तस्मिन् कस्यचित् धर्मस्य विधानं वा निषेधो वा न युज्यते। तर्हि तत्र सिद्धान्तः उच्यते, भो तत्तु जड़ पदार्थेषु तथा नियमः वर्तते, ब्रह्मणः तावत् स्वप्रकाशत्वं वर्तते इति कृत्वा स्वप्रकाशत्वादेव ब्रह्मणि संशय विपर्ययादि राहित्यं तस्मिन् कस्यचित् धर्मस्य विधानं वा निषेधो वा युज्यते इति। जड़ पदार्थानां तावत् प्रकाश संबंधं विना ज्ञानमेव न भवति इति कृत्वा तत्र कस्यचित् धर्मस्य विधानार्थं चैतन्य संबंधः ज्ञान विषयत्वं तत्र अपेक्षते, परन्तु ब्रह्मणः तथा अपेक्षा नास्ति इति उक्ते तत्र अपरः प्रश्नः अवतिष्ठते। ब्रह्मणि स्वप्रकाशत्वम् अस्ति इति भवता उक्तं, तत्र ब्रह्मणि स्वप्रकाशत्वम् अस्ति इत्यत्र मानं किम् इति। तर्हि अवश्यं तत्र किमिति वक्तव्यं, काचित् श्रुतिः तत्र मानम् इति। शुद्धं स्वप्रकाशम् इति एका श्रुतिः तत्र ब्रह्मणः स्वप्रकाशत्वे मानम् इति कथिते। शुद्धं स्वप्रकाशम् इति श्रुतिजन्यः यः बोधः अस्ति तस्मिन् बोधे किं ब्रह्म विषयः भवति इति प्रश्नः कार्यः। तर्हि शुद्धं स्वप्रकाशम् इति वाक्यजन्य बोधे यदि शुद्धं ब्रह्म विषयः इत्युच्यते तर्हि पुनः शुद्धस्य ब्रह्मणः वृत्तिव्याप्यत्वम् आयाति, पुनः वृत्तिव्याप्यत्वेन व्यभिचारः तदवस्थो भवति। अतः अवश्यं किमिति वक्तव्यं, शुद्धं स्वप्रकाशम् इति वाक्यजन्यः शब्दजन्यः यः बोधः वर्तते तत्र शुद्धं ब्रह्म न विषयः इति। तर्हि शुद्धं ब्रह्म यदि तत्र न विषयः तर्हि शुद्धस्य ब्रह्मणः स्वप्रकाशत्वं कथं सिद्ध्यति? यदि तस्य स्वप्रकाशत्वं न सिद्ध्यति तर्हि प्राक्तनदोषाः तथैव तिष्ठन्ति। तर्हि शुद्धं स्वप्रकाशम् इति वाक्येन तत्र स्वप्रकाशत्वं कथं सिद्ध्यति इति प्रश्नः भवति। तत्र उच्यते, शुद्धं स्वप्रकाशम् इति वाक्येन साक्षात् तत्र स्वप्रकाशत्वं सिद्ध्यति इति न, परन्तु शुद्धं स्वप्रकाशम् इति वाक्यस्य लक्षणया अशुद्धत्वम् अस्वप्रकाशत्वं व्यापकम् इत्यर्थः स्वीक्रियते। तथा च अत्र अशुद्धत्वम् इत्यस्य शुद्धभिन्नत्वम् इति नार्थः। तथा यदि स्वीक्रियते तर्हि पुनः प्रतियोगिविधया शुद्धं ब्रह्म तत्र प्रविशति इति कृत्वा पुनः तस्य वृत्तिविषयत्वं स्यात्। अतः अशुद्धत्वम् इत्यस्य उपहितत्वम् इत्यर्थः। तथा च उपहितत्वम् अस्वप्रकाशत्व व्यापकम्, उपहितत्वम् अस्वप्रकाशत्वस्य व्यापकम्। अत्र उपहितत्वं व्यापकम्, अस्वप्रकाशत्वं व्याप्यम्। अस्तु, अनेन कथं ब्रह्मणि स्वप्रकाशत्वं सिद्ध्यति इति चेत्, यथा वह्निः धूमव्यापकः इत्यत्र धूमाभावः वह्न्यभावव्यापको भवति, तेन च वह्न्यभावेन धूमाभावः तत्र यथा अनुमातुं शक्यते
तथा उपहितत्वम् अस्वप्रकाशत्वव्यापकम् इति कथिते अस्वप्रकाशत्वाभावः उपहितत्वाभावस्य व्यापकः भवति इति कृत्वा तेन च उपहितत्वाभावेन अस्वप्रकाशत्वाभावः अनुमातुं शक्यते इति कृत्वा ब्रह्मणि शुद्धे उपहितत्वाभावेन अस्वप्रकाशत्वाभावः अनुमीयते इति इत्थं तत्र शुद्धे स्वप्रकाशत्वं सिद्ध्यति इति यदि कथयति तर्हि अपरः क्लेशः वर्तते। शुद्धं स्वप्रकाशम् इति वाक्येन साक्षात् शाब्दबोध विषयत्वं शुद्धस्य नास्ति इति कथयन् परम्परया भवान् अनुमानजन्य बोध विषयत्वं ब्रह्मणः आनीतवान्। तर्हि तादृशं वृत्तिव्याप्यत्वं पुनः ब्रह्मणे आगतं खलु इति चेत् तत्र उच्यते शुद्धं स्वप्रकाशम् इति वाक्यं लक्षणया वा शक्त्या वा तत्र ब्रह्मणः स्वप्रकाशत्वं न बोधयति, अपि तु तत्र इत्थं चिन्तनीयमस्ति यस्य तावत् वह्निः धूमव्यापकः इति व्याप्तिज्ञानं वर्तते, यस्य वह्निः धूमव्यापकः इति व्याप्तिज्ञानं वर्तते तस्य पुरुषस्य क्वचित् वह्निः नास्ति इति ज्ञायते चेत् वन्यभाववति देशे तस्य पुरुषस्य धूमविषयकः संशयो वा धूमः अस्ति न वा इति संशयो वा धूमः वर्तते इति निश्चयो वा व्यतिरेकः वा विपर्ययो वा न भवितुमर्हति। तर्हि तद्वदेव प्रकृते अशुद्धत्वम् अस्वप्रकाशत्वव्यापकम् इति व्याप्तिज्ञानवतः पुरुषस्य अशुद्धत्वम् उपहितत्वम् अस्वप्रकाशत्वव्यापकम् इति व्याप्तिज्ञानवतः पुरुषस्य तावत् शुद्धत्वाभाववति उपहितत्वाभाववति अस्वप्रकाशत्वम् अस्ति न वा इति संशयो वा अस्वप्रकाशत्वम् अस्ति इति विपर्ययो वा न भवितुमर्हति इति कृत्वा शुद्धे ब्रह्मणि उपहितत्वाभाववति अस्वप्रकाशत्वम् अस्ति इति विपर्ययो वा अस्वप्रकाशत्वम् अस्ति न वा इति विपर्ययो वा संशयो वा न भवितुमर्हति इति कृत्वा एवं व्याप्तिज्ञानवतः पुरुषस्य शुद्धे ब्रह्मणि स्वप्रकाशत्वं पर्यवस्यति इति शुद्धं स्वप्रकाशम् इति वाक्येन शुद्धे ब्रह्मणि स्वप्रकाशत्वं पर्यवस्यति न तु शक्त्या वा लक्षणया वा वृत्त्या अयमर्थः बुध्यते। तर्हि शुद्धस्य ब्रह्मणः स्वप्रकाशत्वम् इत्थं सिद्धम्, न केवलं शुद्धं स्वप्रकाशम् इत्यत्र एवं चिन्तनम्, अपि तु शुद्ध ब्रह्म विषयकं यद्यद् वाक्यं भवति प्रागुक्तं शुद्धं न दृश्यम् इति, शुद्धं न मिथ्या इति च उक्तं किल, तर्हि शुद्धं न मिथ्या शुद्धं न दृश्यम् इत्यत्र सर्वत्रापि अशुद्धत्वं दृश्यत्वव्यापकम् अशुद्धत्वं मिथ्यात्वव्यापकम् इति व्याप्तिं सम्पाद्य तथा सति उपहितत्वाभाववति शुद्धे दृश्यत्वाभावः पर्यवस्यति, उपहितत्वाभाववति शुद्धे मिथ्यात्वाभावः पर्यवस्यति इत्येवं तत्र क्रमः द्रष्टव्यः। तर्हि इत्थं रूपेण शुद्धस्य ब्रह्मणः स्वप्रकाशत्वादिकं सिद्ध्यति, एतादृशस्य दृश्यत्वाभावोऽपि सिद्ध्यति इति कृत्वा शुद्धस्य ब्रह्मणः मिथ्यात्वमपि नास्ति दृश्यत्वमपि नास्ति इति कृत्वा इदं शुद्धं ब्रह्म सर्वप्रत्ययवेद्यं न भवति, अतः तत्र साध्यमपि नास्ति हेतुरपि नास्ति इति कृत्वा व्यभिचारो नास्ति। तर्हि सर्वप्रत्ययवेद्येऽस्मिन् ब्रह्मरूपे व्यवस्थिते इति वचनस्य विरोधो भवति वा? न, तत्र सर्वप्रत्ययवेद्यत्वं तावत् न शुद्धस्य ब्रह्मणः अपि तु उपहितस्यैव ब्रह्मणः भवति। उपहितस्य ब्रह्मणः तावत् मिथ्यात्वमपि वर्तते इति कृत्वा मिथ्यात्वाभाववति हेतुतत्वम् इति व्यभिचारोऽपि न भवति इति कृत्वा तद्वचन विरोधोऽपि नास्ति। तर्हि इत्थं रूपेण तत्र सर्वप्रत्ययवेद्येऽस्मिन् ब्रह्मरूपे व्यवस्थिते इति वचनमादाय विचारः प्रस्तुतः वर्तते इति एवं विषयं प्रस्तुत्य विरमामि। अवकाशं दत्तवद्भ्यः सर्वेभ्यः अपि धन्यवादान् च समर्पयामि। लक्षणया पर्यवसितार्थं स्वीकृत्य तत्र कथं शुद्धं स्वप्रकाशम् इत्यत्र तात्पर्यं निरूपणीयं भामती प्रस्थानरीत्या इति सम्यक् निरूपितवद्भ्यः आदित्यप्रकाशसुतारवर्येभ्यः धन्यवादाः। अधुना केन्द्रीयसंस्कृतविश्वविद्यालयस्य
हिमाचलप्रदेशस्थ बलाहर श्री वेदव्यास परिसरे सहायकाचार्य वेदांत सहायकाचार्य रूपेण कार्यं कुर्वाणा वर्तते डॉक्टर के मनोज्ञ तामहं संप्रार्थये सुरेश्वराचार्य विरचित नैष्कर्म्य सिद्धो लोकोपकारक तत्त्वानां विमर्शः इति अस्मिन् विषये शोधपत्रं प्रस्तौतु इति। विष्णोस्तत्परमं धाम द्योतमानं निजश्रिया अनन्तामितमद्वैतम् आत्मभूतं पुनातुनः। सर्वेभ्यो नमांसि। सम्प्रति नैष्कर्म्य सिद्धौ लोकोपकारकतत्त्वानां विमर्शः इति विषयम् अधिकृत्य किञ्चित् स्वमतम् उपस्थापयामि। तत्र आदौ सुरेश्वराचार्यस्य जीवनं पश्यामश्चेत् ज्ञातुं शक्यते यत् तेषां ग्रन्थेषु लोकोपकारकतत्त्वानि अवश्यं विराजन्ते एव। सः विश्वविख्यातस्य पूर्वमीमांसाशास्त्रधुरन्धरस्य कुमारिलभट्टस्य अन्तेवासी आसीत्। तस्य धर्मपत्नी नाम उभयभारती। उभयभारती इति संज्ञायाः अर्थः पूर्वोत्तरमीमांसयोः ज्ञात्री साक्षात् सरस्वती इति लोकप्रसिद्धं वर्तते एव। यतो हि शङ्करमण्डनमिश्रयोः शास्त्रार्थसभायां निर्णायकरूपेण सभाध्यक्षा आसीत् इति सर्वविदितमेव। येन कारणेन मण्डनमिश्रः ब्रह्मणः अवतारः इति वदन्ति। किमर्थमिति चेत् बौद्धानां मतप्रचारः वेदविरुद्धः आसीत्। वेदानां तत्र प्रतिपादितयज्ञयागादीनां वैदिककर्मानुष्ठानसंरक्षणार्थं चतुर्मुखब्रह्म स्वयम् आगतः इति किंवदन्ती अस्ति। अतः तादृशः महान् विद्वांसः शास्त्रार्थे पराजितः। आदिशंकराचार्यस्य शास्त्रार्थगतप्रतिज्ञानुसारं सन्यासं स्वीकृत्य सुरेश्वराचार्य नाम्ना प्रसिद्धः। पश्चात् स एव दक्षिणाम्नायस्य शारदापीठस्य शृङ्गेरी मध्यस्थस्य शङ्करपीठम् अधिरोहितवान्। स एव अन्यस्मिन् जन्मनि वाचस्पतिमिश्ररूपेण समागत्य आदिशंकराचार्यस्य ब्रह्मसूत्रभाष्यस्योपरि भाष्यार्थविभागटीका या भामती नाम्ना प्रसिद्धा तस्याः रचयिता अभूत् एवमपि प्रसिद्धिर्वर्तते। एवमेव बहवः ग्रन्थाः एतैः विरचिताः सन्ति। तेषु ग्रन्थेषु अन्यतमः ग्रन्थः वर्तते नैष्कर्म्य सिद्धिनामकः। सिद्धिचतुष्टयेषु अन्यतमं स्थानं भजते अयं ग्रन्थः। अत एव अद्वैतसिद्धि ग्रन्थान्ते आचार्येण श्रीमधुसूदनसरस्वतिना भणितम्। सिद्धीनाम् इष्टनैष्कर्म्य ब्रह्मगानाम् इयं चिरात् अद्वैतसिद्धिरधुना चतुर्थी समजायत इति। तादृशैः विद्वद्भिः विरचितग्रन्थेषु लोकोपकारकतत्त्वानि सन्ति इत्यत्र नास्ति सन्देहः। सुरेश्वराचार्यः स्वयमेव वदति नैष्कर्म्यसिद्धौ आरम्भे न ख्यातिलाभपूजार्थं ग्रन्थोऽस्माभिरुदीर्यते स्वबोधपरिशुद्ध्यर्थं ब्रह्मविन् निकषाश्मसु इति। अनेन ज्ञायते यत् तस्य सुरेश्वराचार्यस्य निरहङ्कारता यथैवं स्वकीयबुद्धिपरिशुद्ध्यर्थम् अत एव लोके मानवानां मध्ये जिज्ञासूनां विदुषां च बुद्धिशुद्ध्यर्थम् एव भवेत् अयं ग्रन्थः इति ग्रन्थकर्तुः तदुद्देश्यं लोकोपकारकत्वं दर्शयति। तद्यथा सर्वादौ ग्रन्थे मनुष्याणाम् अभ्युदयनिश्रेयसप्राप्तिः कथं भवेत् इति विचार्य तत्प्राप्ति उपायानाम् आविष्कारः कृतः। स आविष्कारः चतुर्विधः। तदुक्तं ग्रन्थे अनर्थानर्थ हेतु पुरुषार्थ तद्हेतु प्रकरणार्थ संग्रह ज्ञापनोपन्यासः इति। लोके दृश्यते बहवः अनर्थाः सन्ति, किन्तु येषाम् अनर्थानां कारणं किमस्ति इति ज्ञायते चेत् तस्यानर्थस्य निवारणोपायाः अन्वेष्टुं शक्यते। यथा व्याधिज्ञानमस्ति चेत् व्याधिकारणम् अन्विष्य तदनन्तरं तद् दूरीकरणोपायाः वैद्येन उपदिश्यन्ते, तथैव अयं संसारः त्रिविधतापग्रस्तः अनित्यः अस्ति। उक्तं च गीतायाम् अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् इति। शङ्कराचार्येणापि उक्तं जन्म दुःखं जरा दुःखं जाया दुःखं पुनः पुनः संसारसागरं दुःखं तस्मात् जाग्रत जाग्रत इति। दुःखज्ञानानन्तरं दुःखकारणान्वेषणं करणीयम्। यतो हि दुःखकारणज्ञानानन्तरम् एव तन्निवृत्त्युपाय जिज्ञासा जायते। कारणनिवृत्तौ कार्यनिवृत्तिदर्शनात् सर्वानर्थहेतुं दर्शयति सुरेश्वराचार्यः
नैष्कर्म्य सिद्धौ ऐकात्म्य अप्रतिपत्तिर्या स्वात्मानुभव संश्रया सा विद्या संस्कृतेर्बीजं तन्नाशो मुक्तिरात्मनः इति। चतुर्विध पुरुषार्थेषु धर्मार्थकाममोक्षाख्येषु परमपुरुषार्थरूपेण मोक्षः सर्वत्र प्रसिद्धः। अन्यत्रयम् अभ्युदय इहामूत्रलोकविषयकः। अस्मिन् श्लोके जीवब्रह्मैक्य अप्रतिपत्तिः अर्थात् अज्ञानम् अविद्या एव सर्वानर्थहेतुः इति दर्शयति। उक्तं च भाष्यकारेणापि शोकमोहौ सर्वानर्थबीजभूतौ इति। यद्यपि सर्वानर्थविषये तत्कारणविषये च आचार्येषु विप्रतिपत्तिः न वर्तते, यतो हि सर्वैरपि प्रायः संसारः दुःखमयः, तस्य दुःखस्य कारणम् अहङ्कार ममकारादिकम् इति अङ्गीक्रियते एव। अत्र आदिपदेन एतयोः अहङ्कार ममकारयोः उत्पत्तिस्थानम् अज्ञानं ग्राह्यम्। तथापि अस्यानर्थहेतोः निवृत्त्युपायः यत् मोक्षसाधनं तद्विषये दार्शिकानां विप्रतिपत्तिर्वर्तते इति सुरेश्वराचार्येण नैष्कर्म्यसिद्धौ पूर्वपक्षेण दर्शितम्। पूर्वपक्षरूपेण तत्र आदौ स्वकीयमीमांसाशास्त्रसिद्धान्तं स्थापयति, यतो हि लोके कर्मणः प्रधानत्वात् कर्मणैव पुरुषार्थप्राप्तिः इति दृश्यते। मोक्षस्यापि पुरुषार्थत्वात् कर्मणैव कथं न सिद्ध्येत। उक्तं च गीतायां कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः, स्वकर्मणा समभ्यर्च्य सिद्धिं विन्दति मानवः इत्यादि। अतः यथा कर्मद्वारा पुरुषार्थत्रयस्य प्राप्तिर्भवति, तथैव कर्मणैव मोक्षप्राप्तिरपि भविष्यति इति पूर्वपक्षम् उपस्थापयति। तद्यथा मुक्तेः क्रियाभिः सिद्धत्वात् ज्ञानं तत्र करोति किं, कथं चेत् शृणु तत्सर्वं प्रणिधाय मनो यथा इति। तत्रोच्यते सिद्धान्तः अज्ञानमात्रहेतुत्वात् मुक्तेः कर्म न साधनं, कर्मापमाश्रीनाज्ञानं तमसीवोत्थितं तमः इति। दुःखकारणम् अविद्या, अविद्या विरोधी च विद्या। अतः विद्यया अविद्यानिवृत्तौ दुःखनिवृत्तौ मोक्षः इति। अविद्यैव मोक्षसाधनं न कर्म, अविद्या अविरोधात् कर्मणः इति सिद्धान्तः प्रत्युपस्थापितः। अनेन प्रकारेण अतिसरलतया पुरुषार्थत्रयस्य प्राप्तिः कर्मादिना मोक्षप्राप्तिश्च ज्ञानेन इति निरूपितम्, येन मनुष्यः भ्रान्तः न भवेत्। अत्र इयं शङ्का न कार्या यत् कर्मणाम् उपयोगः मोक्षप्राप्तये सर्वथा नास्ति इति। कर्मणामपि निष्काम अनुष्ठानेन चित्तशुद्धिद्वारा परम्परया आराधुपकारकत्वं मोक्षं प्रति अस्ति एव इति तत्र ग्रन्थे अपि दर्शितम्। यथा शुद्ध्यमानं तु तच्चित्तम् ईश्वरार्पितकर्मभिः वैराग्यं ब्रह्मलोकादौ व्यनत्यथ सुनिर्मलम् इति। मोक्षं प्रति ज्ञानं मुख्यसाधनम् इत्युक्तं, श्रुतिरपि ज्ञानादेव तु कैवल्यम् इति दर्शयति इति। तद्ज्ञानं तस्य कस्य कीदृशम् इति सर्वेषु मानवेषु जिज्ञासा जायते एव, येन लोककल्याणं भविष्यति। तद्विषयेऽपि ग्रन्थेऽस्मिन् निरूपितम् आचार्यैः। प्रत्यगात्मस्वरूपज्ञानं परमात्मस्वरूपज्ञानं तयोः ऐकात्मज्ञानस्वरूपं यस्य अप्रतिपत्त्या सर्वे लोकाः अनर्थभागिनः सन्ति, तद्ज्ञानप्राप्तिसाधनानि अपि श्रवणादीनि अत्र विचारितानि। अनेनैव गम्यते यत् अस्य ग्रन्थस्य नाम नैष्कर्म्यसिद्धिः इति स्थापितम्। निर्गतं कर्म यस्मात् तत् निष्कर्म ब्रह्म, तस्य भावः नैष्कर्म्यं ब्रह्मस्वरूपम्। तस्य नैष्कर्म्यस्य सिद्धिः निश्चयः यस्मिन् सोऽयं ग्रन्थः नैष्कर्म्यसिद्धिः इति। अतः नाम इदं सूक्तं वर्तते। अनेन प्रकारेण नैष्कर्म्यसिद्धिग्रन्थद्वारा सुरेश्वराचार्यैः लोककल्याणमार्गाः अनेकाः दर्शिताः इति संक्षेपेण मया उपस्थाप्य विरम्यते। सर्वेभ्यो समायोजकेभ्यो धन्यवादाः यत् मम कृते अवकाशं दत्तवत्यः। धन्यवादाः के मनोज्ञावर्यायै। अधुना राजीव गांधी परिसरस्य शोधच्छात्रः श्री निरञ्जनभट्टवर्यः स्वपत्रं प्रस्तौति। विषयः नैष्कर्म्यसिद्धो मोक्षसाधनविचारः इति।
नमस्तुङ्गशिरश्चुम्बी चन्द्रचामरचारवे त्रैलोक्यनगरारम्भा मूलस्तम्भाय शम्भवे यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वदृक्तथा सर्वभावपदातीतं स्वात्मानं तं स्मराम्यहम् श्रीराम विश्वेश्वर माधवानाम् ऐक्येन साक्षात् कृतमाधवानां हर्षेण निर्धूततमोरजोभ्यः पादोत्थितेभ्योऽस्तु नमोरजोभ्यः। आचार्यैः गणेशेश्वरभट्टैः तथा महाबलेश्वरभट्टैः अन्ये च गुरुकल्पैः सुरेश्वराचार्याणां ग्रन्थे प्रतिपादित सूक्ष्म तथा दुरूहविचारस्य विषये प्रातः प्रतिपादितम्। एवमहं तत्र सिद्धिग्रन्थे मोक्षविषयम् अधिकृत्य यथामति आकृषि। अत्र नित्यत्वात् मोक्षः पुरुषार्थेषु परमः स्वतः सिद्धे अद्वितीयात्मनि अज्ञानात् द्वैतः प्रतिभासते। अतः अध्यासस्य अविचारित सिद्ध द्वैत वस्तु निमित्त कारणम्। स्वतः सिद्ध अद्वितीय आत्म अनवबोधः सर्वानर्थस्य हेतुः। तदेवोक्तम् ऐकात्म प्रतिपत्तिर्या स्वात्मानुभव संश्रया सा विद्या संसृतेर्बीजं तन्नाशो मुक्तिरात्मनः इति। अग्रे बाध्यमान न जानामि इति प्रकारक अज्ञानाश्रयः कः इति चेत् तत्र तस्य अनात्माश्रयः न किन्तु आत्माश्रय एव इति वदन्ति। इह च पदार्थद्वयं निर्धारितम् आत्मा अनात्मा च। तत्र अनात्मनस्तावत् न अज्ञानेन अभिसम्बद्धम् तस्य स्वरूपमेव हि अज्ञानं न हि अज्ञानस्य अज्ञानं घटते। अतः आत्मनः एव अज्ञानमस्तु अज्ञोऽस्मि इत्यनुभवदर्शनात् सोऽहं भगवो मन्त्रविदेवास्मि न आत्मवित् इति श्रुतिः। अतः अज्ञानम् आत्मनः इति ज्ञातं। तर्हि तस्य अज्ञानस्य कारणं किम् इति चेत् ब्राह्मण्याध्यात्मके देहे लात्वानात्मेति भावना विविच्य ज्ञानाभावः एव अज्ञानस्य कारणम्। एवं भेदभावः भेदज्ञानं सर्वानर्थ संसारस्य कारणम्। भेदसंविदिदं ज्ञानं भेदाभावाश्च साक्षिणी किम् अज्ञाननिवृत्तौ इति चेत् आब्रह्मस्तम्भपर्यन्तैः सर्वप्राणिभिः सर्वप्रकारस्यापि दुःखस्य स्वरसत एव जिहासितत्वात् तन्निवृत्तिः फलम्। किन्तु यथा तैलयुक्तं हस्तं तैलेन प्रक्षालयितुं न शक्यते तथा दुःखनिवारणार्थं क्रियमाण क्रियारूप व्यापारः अपि दुःखमेव जनयन्ति। अतः मोक्षार्थं स गुरुमेवापि गच्छेत्। तत्र नैके सिद्धान्ताः दुःखत्रय निवृत्तिः अथवा पुरुष प्रकृति ज्ञानं मोक्षः इति सांख्याः समाधिभावनार्थ क्लेशतनूकरणार्थाश्च इति योगिनः वैशेषिकास्तु षडिन्द्रियाः तद्विषयाः तदनुभवः तथा शरीरं सुखं दुःखम् एतेषाम् एकविंशतीनां नाश एव मोक्षः इति। एवं तत्र तत्र अस्ति विषयाः। अनिर्वचनीय ख्यातिवादिनां वादिनं विहाय अख्याति अभिनवान्यता ख्यातिवादिनां पक्षे प्रपंच सत्यत्व अंगीकारात् बाधज्ञानं भवत्येव। यदि द्वित्व भावनयापि मोक्षो भवति इति वदामः तर्हि श्रुति विरोधश्च स्यात्। अतः अज्ञानस्य कार्यं भवति संसारः तस्य निवृत्तिः स्वरूपावाप्तिः मोक्षः इति वदामः। अस्तु तादृश मोक्षस्य कारणं किम् इति चेत् ज्ञानं कर्म तयोः समुच्चयः इति त्रित्वमापातम्। अस्तु मोक्षस्य कर्म कारणम् अकुर्वतः क्रियाकाम्या निषिद्धास्त्यजतस्तथा नित्यं नैमित्तिकं कर्म विधिवच्च अनुतिष्ठतः। काम्य निषिद्ध कर्म त्यागेन स्वर्ग नरकादि जन्म न भवति किन्तु देहारंभक कश्चन कर्म अवशिष्यते तस्य धर्म तादृश धर्माधर्मयोः ज्ञानिना सह कर्मिणः अपि समानौ चोद्यपरिहारौ इति वदामः। आरब्ध पुण्यपापानां भोगादेव तयोः क्षयः अकरणे प्रत्यवायात् नित्य नैमित्तिक कर्माचरणं कर्तव्यमेव। यदुक्तं प्रकृति पुरुषयोः सम्यक् ज्ञानम् एकविंशति दुःखध्वंसः समाध्यभ्यासः वा न मोक्षकारणमिति। यदुक्तम् आत्मज्ञानं कारणमिति तदपि नोपपद्यते।
न तु यथावत् स्थित आत्मवस्तु विषय ज्ञानमस्ति प्रतिपादक प्रमाणाभावात्। आत्मा वा अरे द्रष्टव्यः इत्यादीनां कर्मणि अपेक्षित कर्तृ बोधकाः इति अवगन्तव्यम्। कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः इति मन्त्रोऽपि निःशेषं कर्मण्यायुरवासृजत्। अतः न वा आत्मज्ञानं मोक्षहेतुः किन्तु कर्म एव मोक्षकारणम्। लोके ईदृशं कर्म दृष्टम्। उदाहरणार्थं रामः अयोध्यां गच्छति, तत्र विभागत्रयम्। रामकर्तृक अयोध्याकर्मक गमनानुकूल व्यापारः। तत्र पुनः रामः तत्र अह इत्यस्ति, राम प्लस अह तत्र समवायि सम्बन्धः, अयोध्याम् अयोध्या प्लस अम् इति द्वयं तत्रापि समवायः भवतु इत्यादि। तत्र गमनानुकूल व्यापारः फलम्, उपसंहारः व्यापारः फलं भवति। पुनः दशरथस्य पुत्रः इत्यादि इत्यादि लोके दृष्टं। परन्तु इह तु परमार्थे कर्त्रादि भेदो नास्ति। स्वयं स्वं विषयीकरोति, स्वयं जानाति। पुनः वाक्यज्ञानात् मोक्षः इति सुरेश्वराचार्याणामपि मतमस्ति। तत्रापि अखण्डवाक्यार्थः सपदैव भवति इति एकः पक्षः। पुनश्च खण्डवाक्यार्थ प्रथमं खण्डवाक्यार्थः भवति, ततः परम् अखण्डवाक्यार्थो भवति तेन इति विभागः अस्ति। तद्भवतु। किन्तु चतुर्विधस्यापि कर्मकार्यस्य मुक्तौ असम्भवात् न मुक्तेः कर्मकार्यत्वं सम्भवति। नाम मुक्तेः कर्मकारणत्वं न भवति। उत्पत्त्याप्ति विकार संस्कारा ही कर्म सामर्थ्यस्य विषयाः न तद्व्यतिरिक्त विषयोऽस्ति कर्म सामर्थ्यस्य। न मोक्षः कर्म कारणं, मोक्षस्य न कर्म कारणं, तस्यापि अविद्य उपादानत्वात्। न च आत्मज्ञानम् अविद्योपादानम्। कर्मज्ञान समुद्धत्पालन मोहानुपपत्तेः न च क्रिया आत्मज्ञानवत् स्वात्म प्रतिलम्भ काले एव तत्फलेन कर्तारं संबध्नाति। अतः न कर्म कारणं मोक्षस्य। अस्तु ज्ञानकर्म समुच्चयात् मोक्षः भवतु, कर्मणो अंगांगी भावनया स्वप्रधानतया वा भवतु इति चेत् कर्म अज्ञान समुद्भूतमेव, तस्मात् तद्व्यावृत्तौ तन्निवर्तते। नाम कर्म व्यावृत्तौ तत्फलमपि निवर्तते, अतः तदपि नोपपद्यते। किन्तु परम्परया चित्तशुद्धिद्वारा मोक्षः कारणं भवतु, किन्तु वाक्यजनित ज्ञानमेव अद्वितीय आत्मसाधनं साधनस्य हेतुः। ज्ञानेनैव मोक्षः भवतु इत्येवं सुरेश्वराचार्याणां सिद्धान्तः भवति। समयाभावात् उत्तरमपि अग्रे बहु किञ्चित् उक्तमस्ति। पुनश्च समयाभावात् एवम् अत्रैव विरम्यते मया। निरञ्जनभट्टाय धन्यवादाः। अधुना काशी हिंदू विश्वविद्यालयस्य शोधच्छात्रः श्री देवज्योति कुण्डुवर्यः इदानीं स्वपत्रं प्रस्तौति। विषयः नैष्कर्म्यसिद्धौ संसारस्वरूपं ततो निवृत्तिपाय विचारश्च इति। ओम श्री परमात्मने नमः। मया प्रस्तूयमानस्य शोधपत्रस्य शीर्षकमस्ति नैष्कर्म्यसिद्धौ संसारस्वरूपं ततो निवृत्त्युपाय विचारश्च इति। वस्तुतः अयं विषयः अद्वैत वेदांत ग्रंथेषु प्रायः सर्वेषु एव उपलभ्यते। परन्तु नैष्कर्म्य सिद्धौ श्री सुरेश्वराचार्यः कथं विषयम् इमम् उपस्थापितवान् तद्विषये एव पत्रं प्रस्तुतं विद्यते। तत्र सुरेश्वराचार्यः अज्ञानं किम् इति आदौ उपस्थापितवान्, ततः संसारः कः इति उपस्थापितं वर्तते। ततश्च संसारः अनित्यः, ततः निवृत्तिः कथं भवति इति विचाराः उपस्थापिताः वर्तन्ते। अद्वैत वेदान्तस्य ग्रन्थेषु प्रमुखतया जीवात्मनोः ऐक्यप्रतिपादनं दृश्यते।
विविधाः ग्रन्थकाराः स्वयुक्तिभिः तद्रचितग्रन्थेषु आत्मस्वरूपं प्रतिपादितवन्तः। तेषु एव ग्रन्थेषु अन्यतमः विद्यते नैष्कर्मसिद्धिः इति। अत्र शोधपत्रे आदौ मया अज्ञानस्वरूपम् उक्तं वर्तते। अज्ञानविषये वयं श्रुतवन्तः। अज्ञानं तु सदसद्भ्याम् अनिर्वचनीयं त्रिगुणात्मकं ज्ञानविरोधि भावरूपं यत् किञ्चित् इति। वेदान्तसारेऽपि इयम् उक्तिः वर्तते एव। अज्ञानं न सत् नापि असत् तद् अनिर्वचनीयं। पुनश्च भगवद्गीतायामपि अज्ञानविषये विचारः वर्तते। तत्र गुणत्रययुक्तम् अज्ञानमेव सम्पूर्णं जगत् चालयति इति उक्तं वर्तते। तत्र श्लोकः एवं वर्तते, दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान् तरन्ति ते इति। अज्ञानसत्त्वे ज्ञानाभावात् इदं ज्ञानविरोधी इति उच्यते। श्री सुरेश्वराचार्यः अत्र अज्ञानविषये एवम् आह, ऐक्यात्मा प्रतिपत्तिर्या स्वात्मानुभव संश्रया सा विद्या संसृतेर्बीजं तन्नाशो मुक्तिरात्मनः। अत्र संसृतेः बीजम् अविद्या इत्युच्यते। अर्थात् अज्ञान कारणादेव संसारः अयं सृष्टः इति अवगम्यते एव। पुनः अज्ञान कारणादेव स्वकण्ठस्थितं भूषणं पुनः सन्धाने प्रवृत्तो भवति जनः इति अयं कश्चित् प्रसङ्गः नैष्कर्मसिद्धौ आगच्छति। यथा अस्माकं कण्ठे किञ्चित् भूषणं वर्तते, परन्तु तद् भूषणं वयं ज्ञातुं न प्रभवामः तदत्र अस्ति इति। अतः तत् बहिः कुत्रचित् देशे वयं अस्ति इति ज्ञात्वा तत्र तस्मिन् तद्देशं प्रति प्रवृत्तिर् मम जायते। तद्विषये एवम् उदाहरणच्छलेन श्री सुरेश्वराचार्यः अज्ञानस्वरूपम् उक्तवान्। तत्र श्लोकः एवम् अस्ति, लिप्सते ज्ञानतो लब्धं कण्ठे चामिकरं यथा वर्जितं च स्वतो भ्रान्त्या छायायाम् आत्मनो यथा इत्यादि। एवम् अज्ञानस्वरूपम् उक्त्वा ततः संसारः कः इति उच्यते। संसार अज्ञानस्य आवरणं विक्षेपः इति शक्तिद्वयमस्ति। आवरणशक्त्या आवरणं क्रियते, विक्षेपशक्त्या जगतः सृष्टिर्भवति। घनच्छन्नदृष्टिर्घनच्छन्नमर्गम् इत्यादि श्लोकस्तु अस्माभिः ज्ञायते एव। तत्र वाक्यसुधायामपि प्राप्यते, विक्षेपशक्तिर्लिङ्गादि ब्रह्माण्डान्तं जगत् सृजेति। भगवद्गीतायां संसारवृक्षस्य विषयेपि चर्चा विहिता वर्तते। ऊर्ध्वमूलमधःशाकम् इत्यादि श्लोकाः तत्र विद्यन्ते। नैष्कर्मसिद्धौ श्री सुरेश्वराचार्येण उक्तमस्ति, एवं चङ्क्रम्यमाणोऽयम् अविद्या कामकर्मभिः पाशितो जायते कामी म्रियते चासुखावृतः। वयं जानीमः अविद्यया कामेन कर्मणा च बद्धाः दुःखावृताः कामिनः पुनः पुनः जायन्ते पुनश्च म्रियन्ते, अर्थात् संसारचक्रे आवर्तन्ते इति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्यादि श्लोकास्तु बहु प्रसिद्धाः एव। एवं अज्ञानस्य यद्बन्धनम्, अज्ञानरूपं यद्बन्धनं वर्तते तद्बन्धननाशेनैव आत्मज्ञानं स्वयं भासते। तत्र उदाहरणमपि एवं वक्तुं शक्यते यत् कस्याञ्चित् पुष्करिण्यां कश्चित् घटः, जलपूर्णः घटः भासते। तस्मिन् घटेऽपि जलं वर्तते, पुष्करिण्यामपि जलं वर्तते। अयं घटः यः वर्तते सा अविद्यारूपः इति वक्तुं शक्यते। यदा अविद्यायाः नाशो भविष्यति तदैव घटस्थस्य जलस्य पुष्करिणीस्थस्य जलस्य च सम्मिश्रणं भविष्यति। तदा एतद् उदाहरणानुसारमेव अस्माभिः अज्ञाननाशादेव आत्मज्ञानं स्वयं भासते इति वक्तुं शक्यते। एवम् अग्रे नैष्कर्मसिद्धौ संसारात् निवृत्त्युपायविचारः वर्णितः। संसारः कः इति तु ज्ञात एव। संसारः वस्तुतः मिथ्याभूतः। संसारस्य त्यागेन एव ब्रह्मस्वरूपं स्वयं ज्ञातुं शक्यते। गीतायामपि संसारवृक्षस्य मूलम् उपरि अस्ति, न रूपमस्त्येह ततोपलभ्यते इति श्लोकाः वर्तन्ते। अज्ञाननाशादेव बन्धननाशः तेन च आत्मज्ञानं जायते इति ज्ञातम्।
अतएव अज्ञानरूपस्य आवरणस्य केवलं नाशः विधातव्यः। इयम् अज्ञानमेव संसारबीजम् इत्युच्यते। तथा हि उक्तम् ऐक्यात्मप्रतिपत्तिर्या इति श्लोकस्तु पूर्वं मया उक्तमेव, इति श्लोकः उक्तः एव। जगदिदं कामनामयम्, अज्ञाननाशेनैव कामनानाशः, कामनानाशाच्च निवृत्तिर्भवति। अस्मिन् विषये अपि श्लोकः वर्तते। श्रुतिश्चेमं जगादार्थं कामस्य विनिवृत्तये तन्मूला संसृतिर्यस्मात् तन्नाशो ज्ञानहानतः। एवं श्रुतौ अपि विविधेषु ग्रन्थेषु श्रुतिषु अपि संसारस्य किं स्वरूपम् इति उक्तमेव वर्तते। पुनश्च ततः निवृत्तिः कथं भवति इति उक्तं वर्तते। पुनश्च अस्माभिः आदौ चित्तशुद्धिः चित्तस्य शुद्धिः करणीया। तदर्थं नित्यकर्माणाम् अनुष्ठानं करणीयं, निषिद्धकर्माणि न अनुष्ठेयानि। एतत् सर्वमपि नैष्कर्मसिद्धौ श्लोकानुसारेण श्रीमता सुरेश्वराचार्येण सम्यक् वर्णितं वर्तते। अत्र समयाभावात् एते एव विचाराः संक्षेपेण मया केवलम् उक्ताः इत्युक्त्वा समयाभावात् अत्र विरमामि। सर्वेभ्यः धन्यवादाः। देवज्योतिकुण्डुवर्येभ्यः धन्यवादाः। अधुना अस्य सत्रस्य अध्यक्षवर्यान् आचार्यान् महाबलेश्वर पी भट्टवर्यान् सम्प्रार्थये यत् भवन्तः आध्यक्षं ऊढ्वा आध्यक्षवचोभिः अस्मान् अनुगृह्णन्तु। एवमेव नैष्कर्म्यसिद्धौ तत्त्वमसि वाक्यार्थविचारः इति अमुं विचारमपि बोधयन्तु इति। इति स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अत्र नैष्कर्म्यसिद्धौ कश्चन मङ्गलश्लोकः तं पठित्वा अनन्तरमेव अग्रे गच्छामि। खानिलाब्ध्यग्नि अब्ध्यरित्यन्तं खानिलाग्नि अब्ध्यरित्यन्तं सुरक्पणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे। आकाशादि पृथिवीपर्यन्तम् अथ पृथ्वीप्रति पञ्चभूतात्मकं यत् जगत् रज्जौ सर्पमिव आरोपितं वर्तते। यस्मिन् आरोपितं वर्तते तं हरिं बुद्धिसाक्षिणं, बुद्धेः साक्षी साक्षिणम् आत्म प्रत्यात्मस्वरूपं जीवपरमात्मनः ऐक्यं तादृशं ब्रह्मस्वरूपं नमस्करोमि इति ते मङ्गलश्लोकं कुर्वन्ति। तत्र उपस्थिताः विद्वांसः श्रेष्ठाः छात्राश्च अस्मिन् सत्रे अन्तर्जालमाध्यमेन 6 जनाः अत्यन्तं प्रौढितया च सामान्यरूपेण च पत्रप्रस्तावं कृतवन्तः। इदानीं मदुपरि कार्यद्वयमस्ति। तेषां प्रस्तुतिकर्तॄणां तात्पर्यमपि वक्तव्यं, पुनः मदीयं किञ्चित् प्रस्तुतिः अथवा प्रस्तुतिः कर्तव्या अस्ति। मदीयम् इत्युक्तौ मद्विषये, मद्विषयं मयापि कश्चन विषयः स्वीकृतः, तस्मिन् विषयेपि वक्तव्यं। प्रथमं मद्विषये किञ्चित् उक्त्वा, मद्विषय नाम मया मनसि सम्बद्ध अथवा विचारितविषये उक्त्वा अनन्तरम् अध्यक्षं कर्तव्यं निर्वहिष्यामि। प्रथमं तावत् न्यायसूत्रं मया किञ्चित् स्मर्यते। न्यायोपबृंहितं गौतमस्य सूत्रम्, आचार्यप्रणीतं न्यायोपबृंहितं सूत्रम्।
दुःख जन्म प्रवृत्ति दोष मिथ्याज्ञानानां पूरा उत्तरोत्तर अपाये तदनन्तरापाय अपवर्गः इति। तत्र दुःखं सर्वे निवारयितुम् इच्छन्ति। त्रिविधम् अनेकविधं दुःखमस्ति। त्रिविधं दुःखम् अभवत्। दुःखं मात्रम् इत्युक्ते न, सुखमपि। दुःखमपि अस्माकं दुःखं त्यक्तव्यमेव खलु। एवमेव सुखमपि त्यक्तव्यं भवति। दुःखयोः उभयोरपि कारणं कर्म। दुःखस्य कारणं किम् इति चेत् शरीरग्रहणं। शरीरं स्वीकृत्य खलु सुखदुःखभोगः अनुभूयते। शरीरं कारणं। शरीरस्य किं कारणं चेत् कर्म कृतं। पूर्वं कर्म कृतं तत्फलम् इदानीं भोक्तव्यं कायेन वाचा मनसा त्रिकरणेन कर्म कृतमस्ति। तत्सर्वमपि दुःखं सुखं वा उभयं देहेन भोक्तव्यम्। अतः कर्मणः फलं किं, कर्मणः कारणं किं चेत् रागद्वेषौ। यद् अपेक्षितं तत् प्राप्तये कर्म करोति, यद् अनपेक्षितं तद् मास्तु तत् परित्यागाय कर्म करोति। तस्मात् सर्वदा सर्वमपि अनपेक्षितं न भवति, सर्वदा सर्वमपि अपेक्षितमपि न भवति। देशकाल अनुसारेण कदाचित् इष्टं भवति, कदाचित् तदेव अनिष्टं भवति। यद् इष्टं तदेव कालान्तरे अनिष्टं, यद् अनिष्टं तत् कालान्तरे इष्टं। तस्मात् इष्टम् अनिष्टं च अस्माकं कर्मानुसारेण भवति, इच्छानुसारेण। तर्हि रागद्वेषौ तत्र मूलं। रागद्वेषवशात् इष्टानिष्टप्राप्तये कर्म करोति। रागद्वेषौ कुतः भवतः इति चेत् रागद्वेषयोः कारणं द्वैतज्ञानं, द्वैतबुद्धिः। द्वैतमस्ति, एकमेव अस्ति चेत् स्वीकर्तव्यमेव भवति। तथा नास्ति चेत् अनेकं वर्तते चेत् इदं स्वीकर्तव्यं वा इदं स्वीकर्तव्यं वा भवति। आपणे गच्छामश्चेत् सारी इत्यादि बहु प्रदर्श्यन्ते, तत्र सहस्रशः दृष्ट्वा एकमेव स्वीकुर्वन्ति, किन्तु एकमेव लास्ट् पीस् भवति चेत् तदेव स्वीकुर्वन्ति, अनिवार्यम्। एवमेव तत्र द्वैतं नाम केवलद्वैतं न, अनेकधा भासते द्वैतं। द्वैतं किमर्थं भासते? अद्वैतं न ज्ञायते। अद्वैतं न ज्ञायते, अतएव द्वैतं ज्ञायते। तर्हि तस्य मूलं किं चेत् अज्ञानं। तर्हि एतावत्पर्यन्तं किं निर्णीतं चेत् अज्ञानं किं करोति? अद्वैतम् आच्छादयति। अद्वैतम् आच्छादयति। तस्मात् अद्वैतस्वरूपम् अस्माभिर्न ज्ञायते। आत्मा स्वरूपम् अद्वैतमेव। तस्मात् अद्वैतं यदा न जानाति तदानीं द्वैतं जानाति। अज्ञानं तस्मात् किं करोति चेत् दुःख दोष दुःख दोष प्रवृत्ति मिथ्याज्ञानानां उच्यते। मिथ्याज्ञानं तु अत्र अनिर्वचनीयम् अज्ञानं। तद् मिथ्याज्ञानं किं करोति? अद्वैतम् आच्छादयति। अद्वैतम् आच्छादयति चेत् द्वैतं पश्यति। यदा द्वैतं पश्यति रागद्वेषौ भवतः। रागद्वेषाभ्यां कर्म करोति। कर्मवशात् देहप्राप्तिः, देहप्राप्तौ सुखदुःखानुभवः। किञ्च संसारस्य सर्वस्यापि मूलम् अज्ञानम्। अज्ञानं किं ज्ञानम्? अद्वैत ज्ञानम्। तस्मात् अद्वैतज्ञानम् अपेक्षितम्। अद्वैतज्ञानं नाम द्वैतज्ञानं। तर्हि अद्वैतज्ञानं कथम् उदेति? आत्मस्वरूपज्ञानेन भवति। आत्मस्वरूपं किमिति चेत्, आत्मस्वरूपं किमिति बोधयन्ति जीवात्मपरमात्मनोः ऐक्यज्ञानं। द्वैतमित्युक्तौ जडचेतनभेदः। जडचेतनभेदः दृग्दृश्ययोर्भेदः ज्ञातव्यः। दृग्दृश्ययोः भेदः सामान्यरूपेण न भवति। तत्र अस्माभिः प्रत्यक्षमानम् इदं चेतनम् इदम् अचेतनं च निर्णयितुं न शक्यते। चेतनं किं चेतनं किम् अचेतनं चेत् शास्त्रप्रमाणं विना, शास्त्रेण विना चेतनाचेतननिर्णयः न भवति। चेतनम् एकमेव भवति। तद् व्यवहारे
अत्र ईश्वरचैतन्यं जीवचैतन्यम् इति वदामः। परमात्मा वस्तुतः चेतनम् एकमेव। अचेतनं तु चेतनेन दृश्यं भवति। दृक् दृश्यम् इति द्वयमेव। दृक् भवति आत्मा, दृश्यं तद्भिन्नं सर्वम् अनात्मा, एवं भवति। तद् आत्मा तु अनेकदा भासते, तद् भ्रान्त्या। अत एव वेदान्तेषु महावाक्यानि प्रवृत्तानि। 4 महावाक्यानि सन्ति। 4 महावाक्यानि, एकैकस्य वेदस्य एकैकं महावाक्यम्। परन्तु प्रसिद्धमेव अस्ति, जानन्ति, तथापि अत्र तत्त्वमसि वाक्यं मया निरूपणीयमस्ति। तत्पूर्वं किमर्थं तत्त्वमसि वाक्यमेव निरूपणीयं, तस्य प्राधान्यं किम् इत्युक्तौ वक्तव्यं खलु। सामान्यतया उक्त्वा अनन्तरं विशेषः उक्तः। महावाक्यानि भवन्ति, 4 महावाक्यानि, एकैकस्य वेदस्य एकैकं महावाक्यम्। प्रथमं ऋग्वेदस्य एकं महावाक्यं प्रज्ञानं ब्रह्म, ऐतरेयोपनिषदि आगम्यते। अनन्तरं यजुर्वेदस्य महावाक्यम् अहं ब्रह्मास्मि। अनन्तरं भवति सामवेदस्य तत्त्वमसि। अनन्तरम् अथर्ववेदस्य भवति माण्डूक्योपनिषदि भवति अयमात्मा ब्रह्म। एतेषां सर्वेषां महावाक्यानाम् अर्थस्तु एक एव, अखण्डं ब्रह्म। ब्रह्मैव ब्रह्मस्वरूपमेव भवति। ब्रह्मस्वरूपमेव तदेव अत्र महावाक्यस्य निर्गलितोऽर्थः। एकैकं वेदस्य एकैकं महावाक्यं किमर्थं चेत् सर्वस्यापि वेदस्य तत्तद्वेदस्य तात्पर्यं, परमं तात्पर्यं, चरमं तात्पर्यं तस्मिन् महावाक्ये गुम्फितं वर्तते। ऋग्वेदस्य ऋग्वेदस्य तात्पर्यं किमिति चेत् प्रज्ञानं ब्रह्म। एवं सामवेदस्य चेत् तत्त्वमसि इति। एवं यजुर्वेदस्य चेत् अहं ब्रह्मास्मि। अथर्ववेदस्य अयमात्मा ब्रह्म। तस्मात् सर्वे वेदा यत्पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओम् इत्येतत्। ओम् एकाक्षरम्, ओम् इत्येकाक्षरं ब्रह्म इत्युक्तं खलु। तत्रापि ओङ्कार इत्युक्तौ ओङ्कार प्रतीकं भवति चेत् तत् सगुणं भवति, अथवा ओङ्कारवाच्यं सगुणं भवति, ओङ्कारलक्ष्यार्थः भवति परं ब्रह्म। इदानीं 4 महावाक्यानि किमर्थं चेत् तत्र किञ्चित् तेषाम् ऐक्यमस्ति। गुरुः शिष्याय उपदिशति। उपदेशस्वरूपं किम्? उपदेशकाले गुरुः किम् उपदिशति? प्रज्ञानं ब्रह्म। प्रज्ञानं ब्रह्म इति। प्रज्ञानं नाम येनेक्षते शृणोति इदं जिघ्रति व्याकरोति च स्वादु अस्वादु विजानाति तत् प्रज्ञानं। प्रज्ञानं नाम अंतःकरण उपलक्षितं चैतन्यम्। अत्र चक्षुरेन्द्रियद्वारा बहिर्गत अंतःकरणवृत्त्युपलक्षितं चैतन्यं रूपज्ञानं, रसज्ञानम्। एवमेव श्रोत्रज्ञानं। श्रोत्रज्ञानं नाम शब्द श्रवणेन्द्रियद्वारा बहिर्गत अंतःकरणवृत्त्युपलक्षितं चैतन्यमेव। तत्तदिन्द्रियवृत्त्युपलक्षितं चैतन्यं तदेव प्रज्ञानं। संमित् पदेन उच्यते प्रज्ञानम्। अनन्तरं प्रज्ञानं ब्रह्म, तदेव ब्रह्म भवति। देशकालवस्तु भेदरहितं ब्रह्म, तदेव अखण्डं चैतन्यम् एकमेव भवति। एवमेव पुनः तत् किं भवति? एवं प्रज्ञानम् उपदेशकाले किं ब्रह्म उपदिष्टं चेत् प्रज्ञानस्वरूपम् उपदिष्टम्। उपदेशवाक्यं भवति तत्त्वमसि, त्वं तदसि। त्वं तदसि इति अन्वयः। जीवमुद्दिश्य ब्रह्मभावो विधीयते। त्वं जीवम् उद्दिश्य ब्रह्मभावो विधीयते। त्वं तत्त्वमसि इत्यनेन त्वं तदसि इति अन्वयः कर्तव्यः। तत्रापि अखण्डार्थे एव तत्र विवक्षितः। अनन्तरं वदामि। एवमेव तत्त्वमसि वाक्ये उपदेशकाले अखण्डं ब्रह्म बोधयति। तत् उपदेश स्वरूपबोधकं वाक्यं भवति। ऋग्वेदस्य वाक्यं प्रज्ञानं ब्रह्मेति।
अनन्तरं श्रुत्वा किं कर्तव्यं शिष्येण इदं वाक्यम् उपदिष्टं गुरुणा उपदिष्टं शिष्येण तद् अनुसन्धानं कर्तव्यम् एकत्र उपविश्य कथम् अनुसन्धानम् अयमात्मा अयमात्मा ब्रह्म अयमात्मा ब्रह्म इति अनुसन्धानं कर्तव्यम् अयमात्मा ब्रह्म इत्युक्तौ अयं पदेन प्रत्यगात्मा विवक्षितः एवं ब्रह्मपदेन तु चैतन्यम् एवञ्च अयमात्मा ब्रह्म इति पञ्चकोशाभ्यन्तरे पञ्चकोशोपलक्षितं ब्रह्म एवमेव तत्र उपदिष्टं भवति अन्तःकरण उपलक्षितं ब्रह्म अनुसन्धानम् एवम् अनुसन्धान द्वारा अन्ते किं भवति अहं ब्रह्मास्मि इति अनुभवः भवति एवञ्च प्रथमम् उपदेशवाक्यं तत्त्वमसि इति उपदेशस्वरूपं किमिति चेत् विज्ञानं ब्रह्म इति अनुसन्धानम् एकान्ते उपविश्य एकान्ते सुखमास्यताम् इति उच्यते खलु तथा उपदेश अनन्तरं तत्र ब्रह्मणि लग्नो भूत्वा अहं ब्रह्म अयम् आत्मा ब्रह्म अयमिति अनुसन्धानं कृत्वा तस्य अनुभवः अनुसन्धानेन परिपाके जाते अनुसन्धानस्य परिपाके पक्वतायाम् अहं ब्रह्मास्मि इति अनुभवः भवति एवं महावाक्यानामपि किञ्चित् एकसूत्रत्वमस्ति एकसूत्रता तत्रापि विवक्षिता वर्तते एकैकस्य वेदस्य एकैकं महावाक्यं भवति सम्प्रति तत्त्वमसि इति वाक्यं तत्त्वमसि इति उपदेशं परं वाक्यं यतोहि त्वम् इति पदमस्ति खलु त्वं तदसि इति सः शिष्याय उपदिश्यते तत्रापि छान्दोग्ये अयं सन्दर्भः तत्त्वमसि इति एतावन्मात्रं न इदं तु वाक्यं दीर्घमस्ति य एषो अणिमा ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि इति तस्मात् दीर्घं पठामश्चेत् कदाचित् अयम् आत्मा वा अथवा अतत्त्वमसि इति भवति कदाचित् य एषो अणिमः ऐतदात्म्यमिदं सर्वं तत्सत्यं स आत्मा अतत्त्वमसि इति केषाञ्चित् भ्रान्ति अस्तु एतादृश तत्त्वमसि इति तद् वाक्यं भवति तत्त्वमसि इति वाक्येन अखण्डार्थबोधः कथं भवति इति जिज्ञासा भवति यतोहि अत्र निष्कर्मसिद्धौ प्रथमं समुच्चयवादस्य खण्डनम् अनन्तरं द्वैतमिथ्यात्वम् अनन्तरं तत्त्वमसि वाक्यस्य विचारः अनन्तरम् उपसंहारः एवं भवति तत्र वाक्यादेव बोधः भवति वाक्याद् अपरोक्षज्ञानं कथं भवति तद् महान् विषयः वर्तते तत्र इदानीं तत्त्वमसि इत्यस्य बोधः कथं भवति इति सम्बन्धत्रयेण प्रकारत्रयेण तत्त्वमसि वाक्यार्थः भवति अखण्डार्थः भवति इति वदन्ति एकं भवति तत्र सामानाधिकरण्यञ्च विशेषणविशेषत लक्ष्यलक्षणसम्बन्धः पदार्थप्रत्यात्मनोः इति तत्र सामानाधिकरण्यं भवति सामानाधिकरण्यमपि चतुर्विधं भवति विशेषविशेषभावेन सम्बन्धः नीलम् उत्पलम् इत्युच्यते चेत् नीलाभिन्नम् उत्पलं विशेषविशेषभावसम्बन्धः बोध्यते अध्यासे सामानाधिकरण्यम् इदं रजतम् इति भवति इदं रजतम् अध्यासे अनन्तरं बाधायां सामानाधिकरण्यं यस्थाणुः स पुमान् स्थाणुः स्थाणुत्वेन सा स्थाणुर्न बाधा यस्थाणुः स पुमान् एवं भवति एवम् अभेदे सामानाधिकरण्यं सोऽयं देवदत्तः सोऽयं देवदत्तः इति लौकिकम् उदाहरणं एवं श्रौतम् उदाहरणमपि अस्ति तत्त्वमसि इति अभेदे सामानाधिकरण्यं तस्मात् एवं सामानाधिकरण्यं चतुर्धा सामानाधिकरण्यं बोध्यते प्रकृते तत्त्वमसि इत्यत्र अभेदे सामानाधिकरण्यं तत्र अभेद तत् त्वं तदिति एकं पदं त्वमिति एकं पदम् उभयोरपि
पदम् अर्थः एकः भवति एकस्मिन्नेव अर्थे उभयोः तात्पर्यमस्ति किञ्च विभक्तिगतसामानाधिकरण्यमस्ति नीलो घट इत्युक्ते नीलाभिन्नो घटः खलु इत्यर्थः नील इति तत्र नीलः घटः उभयोरपि तथैव भवति अत्रापि तत् त्वम् इति उभयोरपि एकवचनम् अस्ति एका विभक्तिरस्ति तस्मात् तयोः अभेदः अस्ति इत्यभेदः बोध्यते इत्युच्यते अभेदे सामानाधिकरण्यं भवति सामानाधिकरण्यं एवञ्च तत् त्वम् अनयोः अभेदः बोध्यते अभेदस्तु तत्र विभक्तिगतसामानाधिकरण्येन अभेदार्थः अत्र विवक्षितः अनन्तरं भवति विशेषविषयेण भावः एवं तत्र उदाहरणे चेत् सोऽयं देवता सः अयं सः इत्यपि प्रथमा एकवचनम् अयम् इत्यपि प्रथमाविभक्तं सः तद्देशः तत्का विशिष्टः एवम् अयम् एतद्देशे तत्काले विशिष्टः विभक्तिगतसामानाधिकरणं तत्रापि अस्ति सोऽयम् इत्यत्र अभेद विभक्तिगतसामानाधिकरण्येन तत्रापि अभेदः विवक्षितः विशेषणविशेष्यता विशेषणविशेषता कं भवति व्यावृत्तिः विशेषणं व्यावर्तकं विशेषणं व्यावृत्तिः विशेषं भवति एवम् उदाहरणे चेत् देवदत्तः सः देवदत्तः एतस्मात् देवदत्तात् भिन्नो न अयं देवदत्तः तस्मात् भिन्नो न इति भवति सः एतस्मात् भिन्नो न अयं तस्मात् भिन्नो न इत्युक्तौ कोऽर्थः व्यावर्तकं व्यावर्त्यम् इति व्यावर्तकव्यावर्तभावेन विशेषविशेषभावः इत्युक्तौ तत्पदेन ईश्वरः बोध्यते परोक्षं चैतन्यं त्वम्पदेन अपरोक्षं चैतन्यं सर्वज्ञत्वादिविशिष्टः ईश्वरः तत्पदेन बोध्यते किञ्चिज्ञत्वादिविशिष्टः जीवः बोध्यते तत्र तु व्यावर्तम् अयं त्वं तस्मात् भिन्नो न सः एतस्मात् भिन्नो न एवं भवति एवञ्च स एव अयमेव सः एवं तथैव देव स्वयं देवदत्तत्र एतस्मात् देवदत्तः सः देवदत्तः भिन्नो न तस्मात् अयं भिन्नो न तस्मात् उभयोरपि देवदत्तस्वरूपं स्वीकृत्य अभेदः व्यावर्तकं व्यावर्त्यं भवति पुनः तत्र लक्ष्यलक्षणसम्बन्धः लक्ष्यलक्षणभावसम्बन्धः भवति लक्ष्यलक्षणभावसम्बन्धः किमर्थं स्वीक्रियते चेत् परोक्षं चैतन्यम् अपरोक्षं चैतन्यम् अथवा सर्वज्ञत्वादिविशिष्टम् ईश्वरचैतन्यं तत्पदेन उच्यते एतत्पदेन त्वम्पदेन किञ्चिज्ञत्वादिविशिष्टः जीवात्मा गृह्यते तयोः अभेदः न सम्भवति कुतो न सम्भवति सः सर्वज्ञत्वादिविशिष्टः अयं किञ्चिज्ञत्वादिविशिष्टः सः असंसारी अयं संसारी सः विभुः अयं परिच्छिन्नः एवं परस्परविरुद्धयोः धर्मयोः कथम् अभेदः तस्मात् अपि च प्रत्यक्षेण नाहमीश्वरः इति अनुभवोऽप्यस्ति अहम् ईश्वरः ईश्वरस्तु अन्यः अहमन्यः इति भवति एतादृशभेदः लोकप्रसिद्धः तस्मात् अत्र भेदव्यावृते अपि च किं भवति प्रत्यक्षादिप्रमाणविरोधः भवति विरुद्धयोः धर्मयोः ऐक्यं न सम्भवति तर्हि श्रुतिः तत्त्वमसि इति बोधयति खलु श्रुतिबोधितत्वं स्वीकर्तव्यं चेत् प्रत्यक्षविरोधः भवति सः विरोधो न भवति इति नैष्ठिकर्मे सिद्धो बहुधा उच्यते चक्षुषः विषयो अन्यः एवं तत्र श्रोत्रस्य विषयो अन्यः तयोः भेदः भवति वा न भवति खलु तस्मात् प्रत्यक्षप्रमाणं तु भिन्नभिन्नार्थमेव बोधयति तयोः विरोधेव नास्ति श्रुत्या तत्त्वमसि इति बोध्यते प्रत्यक्षेण भेदस्तु प्रत्यक्षेण दृश्यते चेत् प्रत्यक्षेण दृश्यते चेत् तत् सर्वम् अङ्गीकर्तुं न शक्यते श्रुतिप्रत्यक्षयोर्विरोधः बहुधा वेदान्तशास्त्रे विरोधः परिहृतः प्रत्यक्षं तु दुर्बलं प्रमाणं श्रुतिस्तु प्रबला स्वतः प्रमाणभूता अपौरुषेय तथापि लौकिकव्यवहारानुसारेण लौकिकव्यवहारोपि आवश्यकः खलु प्रत्यक्षापेक्षा श्रुतेः प्रबला चेत् सर्वत्र भवति तस्मात् तात्पर्यवती श्रुतिः प्रबला इति स्वीकृत्य श्रुतेः तात्पर्यं किमिति स्वीकृत्य प्रत्यक्षादिविरोधः
शमनाय विरोध परिहाराय लक्ष्यार्थः स्वीक्रियते प्रमाणान्तरविरोधे लक्ष्यार्थः खलु तत् स्वीक्रियते अत्र कथं स्वीक्रियते त्वं पदेन लक्षितां चैतन्यमात्रं स्वीक्रियते त्वं पदेन लक्ष्यं चैतन्यमात्रं स्वीक्रियते तत्पदेनापि चैतन्यमात्रं स्वीक्रियते चैतन्ययोरभेदः भवति अभेदात् तत्त्वमसीति अभेदः सिद्ध्यति एवञ्च लक्ष्यलक्षणभावसम्बन्धः इत्युक्तौ अत्रापि अहम् अथवा त्वम् इत्युक्ते त्वं पदार्थः अन्यो भवति लक्ष्यार्थः अन्यो भवति इत्युक्तौ जीवः जीवसाक्षी ईश्वरः ईश्वरसाक्षी इति परिभाषायादिषु उच्यते परिभाषादिग्रन्थे अंतःकरण अवच्छिन्नं चैतन्यं जीवः अंतःकरण उपलक्षितं चैतन्यं जीवसाक्षी एवमेव तत्र माया उपहितं माया प्रतिबिम्बितं चैतन्यम् ईश्वरः माया उपहितं चैतन्यम् ईश्वरसाक्षी एवञ्च अत्र माया विशिष्टयोः एवं च अंतःकरण विशिष्टयोर्विरोधेऽपि उपलक्षितयोर्विरोधो नास्ति चैतन्यमेव तत्र विवक्षितं चैतन्ययोर्विरोधो नास्ति तस्मात् अखण्डं चैतन्यं तत्र तत्त्वमसि वाक्येन बोध्यते तत् प्रकारत्रयेण एवं सम्बन्धत्रयेण तत्त्वमसीति वाक्यार्थः बोध्यते इति नैष्कर्म्यसिद्धौ बहुधा वर्णितमस्ति इदं यत्र शाब्दबोधं खलु प्रत्यक्षं कथं भवति इति चेत् शब्दापरोक्षवादोऽपि अत्र विवक्षितो वर्तते वेदान्ते अत्रैव नैष्कर्म्यसिद्धौ दशमस्त्वमसि इति दृष्टान्तं स्वीकृत्य नवसङ्ख्याकाः एकत्र गताः अत्र नद्यां स्नानार्थम् अनन्तरम् आगताः शीघ्रं गच्छामः विरामः खलु अनन्तरं आगमिष्यन्ति इति भीत्या गणनां कृत्वा नव एव सन्ति सर्वे गणनां कृतवन्तः स्वात्मानं विहाय नव एव सन्ति 10 छात्राः गताः नव एव सन्ति कुत्र रोदनम् आरब्धं तदानीं दृष्टान्ते एवम् उच्यते तदानीं कश्चन पान्थः तत्र आगतः किमर्थं रोदनं क्रियते इत्यादि पृष्टं वयं 10 छात्राः आगताः इदानीं नव एव स्मः एकः अत्र कुत्रापि गतः कुत्र गतः जले गतः इति अतः एवमेव गणनां कृत्वा सः दशमम् अस्ति वा कुत्र अस्ति भवता दृष्टं वा इत्यादि परोक्षज्ञानम् अस्ति इति तस्य श्रवण परोक्षज्ञानं दशमम् अस्ति इति परोक्षज्ञानं सम्पन्नम् अपरोक्षज्ञानं न जातम् अपरोक्षज्ञानार्थं तर्हि एकस्यां पङ्क्तौ सर्वे तिष्ठन्तु अहं गणनां करोमि एकः द्वितीयः तृतीयः चतुर्थः इत्युक्त्वा एवं नवमः जाते दशमः त्वं दशमोऽसि दशमस्त्वमसि अहं दशमः अस्मि अपरोक्षज्ञानं सम्पन्नम् एवमेव वेदान्तेषु ब्रह्म प्रतिपादितमस्ति ब्रह्मज्ञानमस्ति ब्रह्मज्ञानं ब्रह्म वेदान्तम् अस्माभिः पठितं पाठितं ब्रह्मज्ञानमस्ति चेत् तत् परोक्षज्ञानमेव संसारः न निवर्तते अहं ब्रह्मास्मि इति अपरोक्षज्ञानम् अपेक्षितम् इत्युक्तौ अहं मनुष्योऽस्मि इति खलु अस्माकं भ्रान्तिः अहं मनुष्योऽस्मि अहं कर्ता अस्मि भोक्ता अस्मि इति अपरोक्षभ्रमः वर्तते अपरोक्षभ्रमः अपरोक्षभ्रमे तद् भ्रमया एव गच्छति अहं ब्रह्मास्मि इति अनुभवः यदा सिद्ध्यति तर्हि समाप्यते एतादृश अपरोक्षज्ञानार्थं सिद्धिकृता नैष्कर्म्यसिद्धौ बहुधा वर्णितमस्ति एवं वेदान्ते सर्वत्र अस्ति तस्मात् तादृश अपरोक्षज्ञानं प्राप्नुमः एतादृश गोष्ठ्यां भागं स्वीकुर्मः गोष्ठ्यां चर्चया छात्राणां बोधः भवति एवं सर्वेषां उक्तं खलु आत्मविदिषु निकषासु अस्माकं बुद्धिः परीक्षा क्रियते तद्वदेव अत्र नैष्कर्म्यसिद्धिग्रन्थः न पाठितः आमूलाग्रं न पठितः इदानीं पठितम् आमूलाग्रं पठितं तत्र बहवः विषयाः आगताः सन्ति तस्मात् सुप्तोपि रात्रौ सुप्तमपि पुरुषं शब्देन आह्वयते खलु उत्तिष्ठति अन्यानि इन्द्रियाणि न प्रवर्तन्ते शब्देव खलु तत् उत्थापयति एवमेव शास्त्रवचनमेव अस्मान् सर्वान् उत्थापयति
तस्मात् शास्त्रम् अधीत्य शास्त्रार्थं मत्वा तत् नितरां चिन्तयित्वा अपरोक्षज्ञानं प्राप्नुमः। शारदाम्बा अस्मान् अनुगृह्णातु, गुरवः अस्मान् अनुगृह्णन्तु। एवमेव गोष्ठी भवतु, गोष्ठ्याः साफल्यं भवतु। एवमेव अवकाशं दत्तवद्भ्यः एवं तत्र संयोजकेभ्यः धन्यवादान् समर्पयामि। अस्मिन् क्षेत्रे दूरे स्थित्वा वयं तत्र बहूनां पत्रप्रस्तुतिं शृण्वन्तः अत्यन्तं सम्यगेव ते विषयान् प्रस्तुत्य अस्मान् सन्तोषं जनयन्तः अस्माकं बुद्धेः विकासं कारितवन्तः। अतः तेभ्यः सर्वेभ्यः धन्यवादान् समर्पयामि। युष्मभ्यः सर्वेभ्यः धन्यवादान् समर्प्य अहं विरमामि। तत्सर्वम्। आचार्याणां वचांसि श्रावं श्रावं पुनः ते दिवसाः आगताः इति भासन्ते। ते हि नो दिवसाः गताः इति अस्माकं दुःखं ते दूरीकृतवन्तः। सम्यक्तया तत्र आध्यक्षम् उक्त्वा एवमेव तत्त्वमसि वाक्यार्थविचारं च ते प्रस्तुतवन्तः। अतः तेभ्यः सप्नोति धन्यवादान् अहं निवेदयितुमिच्छामि। या शाखायाः समन्वयकान् आचार्यान् गणेशेश्वरभट्टावर्यान् सम्प्रार्थये प्रमाणपत्रम् एवमेव सफलं प्रमाणपत्रं दत्त्वा तेषां सभाजनं कुर्वन्तु इति। आचार्याणां जीवननिर्वहणाय ये अंशाः अपेक्षिताः ते सर्वेपि अंशाः आचार्याणां पाठने लभ्यते स्म। पूर्वम् अस्माकं विद्यार्थीजने अस्मभ्यमपि एते पाठितवन्तः। अस्माकमपि गुरवः प्रायः विद्यालये यावन्तः सन्ति तेषां सर्वेषामपि एते गुरवः सन्ति। एवमेव अस्मिन् सत्रे तत्र षड्विद्वांसः तत्र पत्रं प्रस्तुतवन्तः। तेभ्योऽपि कार्तज्ञं वयं विनिवेदयामः। अधुना तत्र प्रमोदभट्टाः कथं भाषन्ते, कथम् आगताः, कथं वेदान्तगोष्ठ्यां किं तेषां कार्यम् इति कदाचित् छात्राणां जिज्ञासा